परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। श्री गुरुभ्यो नमः। उपस्थितान् आचार्यान् प्रणम्य अपवाद पदार्थ विषये पाठः आरभ्यते। ह्यस्तने पाठे व्यापकतावच्छेदक वैशिष्ट्यम स्वाश्रय विषयता व्याप्य विषयता वृत्तित्व संबंधेन वक्तुं न शक्यते। प्राचां ग्रंथ विरोधः अर्थात यत्र एकस्यैव यणः अभ्यासस्यासवर्णे इति सूत्रेण अपवादत्वं विवक्षितं वर्तते, तत्र अन्यतरत्वेन व्यापकत्वमादाय इको यणचि अकस्सवर्णे दीर्घः इत्यनयोः शास्त्रयोः अपि बाधापत्ति स्यात्। तथा सति प्राचीनैः यण एव अपवादत्वम् अभ्यासस्यासवर्णे इति सूत्रे यत् स्वीकृतं वर्तते न तु सवर्णदीर्घयोः, तत् सूत्रं सः सिद्धान्तः विरुध्येत। किंच इष्टस्थले अव्याप्तिः अनिष्टस्थले आद्गुणः अतो गुणे इत्यनयोः उभयोः अपि शास्त्रयोः वृद्धिरेचि इति शास्त्रेण बाधापत्ति स्यात्। यतो हि उभयशास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयता वृत्ति अन्यतरत्वं व्यापकतावच्छेदकं भवितुमर्हति। अतः अन्यतरत्वेन व्यापकत्वमादाय उभय शास्त्रयोः बाधापत्ति स्यात् इति ह्यस्तने पाठे आगतम्। तर्हि प्राचीनमत समर्थनाय अथ च अतो गुणे इत्यस्य वृद्धिरेचि इत्यनेन बाधापत्तिवारणाय च किं करणीयम्? व्यापकतावच्छेदक वैशिष्ट्यं स्वाश्रय विषयता अव्याप्य विषयतावृत्तित्व अव्याप्य विषयत्वावृत्तित्व विषयतावृत्तित्व इति कथनेन विषयतावृत्तित्व विषयता अवृत्तित्व इति संदेहः भवति खलु। तर्हि अव्याप्य विषयत्वावृत्तित्व
व्यापकत्वावृत्तित्व संबंधेन व्यापकतावच्छेदक वैशिष्ट्यं द्वितीय संबंधे वक्तुं न शक्यते एवं खलु। तथा सति इदानीं तद व्यक्तित्वेनैव बाध्यबाधक भावः भविष्यति। यतोहि यदि नोच्यते चेत् व्यापकतावच्छेदक विशिष्टः धर्मः भवति अन्यतरत्वं द्वितीय संबंधे, स्वव्यापकत्वं स्वभिन्नत्वम् इत्युभय संबंधेन व्यापकता तादृश स्थले सर्वत्र व्यापकतावच्छेदक धर्मः भवति अन्यतरत्वं, तद् भिन्नत्वं तद् व्यक्तित्वे वर्तते इति कृत्वा इदानीं तद् व्यक्तित्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य वृद्धिरेचि इत्यनेन आद्गुणः इत्यस्यैव बाधः भवति, न तु आद्गुणः अतो गुणे इत्यनयोः शास्त्रयोः। एवमेव अत्र इयर्ति इत्यादौ सर्वलक्ष्य प्राप्त यणः अपवादत्व निर्णयात् इति प्राञ्चः अत्रापि अभ्यासस्यासवर्णे इति सूत्रं तद्व्यक्तित्वावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य इको यणचि इत्यस्य बाधकः भविष्यति। तथा च प्राचीन ग्रन्थस्यापि संगतिः वर्तते। किन्तु यस्य दोषस्य वारणाय द्वितीयः सम्बन्धः निविष्टः आसीत्। द्वितीयः सम्बन्धः इत्युक्ते व्यापकतावच्छेदक विशिष्ट भिन्नत्वम् इति द्वितीय सम्बन्धे वैशिष्ट्य नियामकतया यः द्वितीयः सम्बन्धः निविष्टः, सः सम्बन्धः इदानीं निवेष्टुं न शक्यते। तथा सति राजन्यः इत्यत्र न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिस्तदवस्था वर्तते। यतोहि अत्रापि यचिभम् इति शास्त्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयतायाः तद्व्यक्तित्वेन रूपेण स्वादिस्व सर्वनाम स्थानेषु इति शास्त्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता व्यापिका भवति। एवंच स्वादिषु सर्वनाम स्थानेषु इत्येतत् सूत्रद्वयजन्य शाब्दबोधीय विषयता द्वय वृत्ति अन्यतरत्वमपि व्यापकतावच्छेदकं भवति। तर्हि अत्रापि द्वितीय संबंध घटक वैशिष्ट्यम् अन्यतरत्वे आगच्छति। स्वव्यापकतावच्छेदकत्वम् अस्ति खलु, अस्ति। स्वपदेन स्वव्यापकतावच्छेदकम् इत्युक्ते यचिभम् इत्येतत् सूत्रीय सूत्र घटक पूर्व पद प्रयोज्य शाब्दबोधीय विषयता अनिष्ठ व्याप्यता निरूपित व्यापकतावच्छेदकत्वम् अन्यतरत्वे अस्ति खलु। एवंच तद्व्यक्तित्वेपि अस्ति। तर्हि द्वितीय संबंध घटक व्यापकतावच्छेदक शब्देन तद्व्यक्तित्वं गृहीतं, तद्व्यापकत्वम् अन्यतरत्वे अस्ति, तद्व्यक्तित्व भिन्नत्वमपि अस्ति। अतः द्वितीय संबंधे स्वव्यापकतावच्छेदक विशिष्ट धर्मः कः जातः? अन्यतरत्व। तद्धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रस्य केवलं स्वादिस्व सर्वनाम स्थानेषु इत्यस्यैव यतिभम् इत्यनेन बाधः स्यात्। एवंच राजन्यः इत्यत्र अंतर्वर्तिनीं विभक्तिमादाय सुप्तिङन्तं पदमिति सूत्रेण पदसंज्ञा स्यात्। पदसंज्ञायां सत्यां न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिश्च स्यात् इति दोषः वर्तते। अस्य दोषस्य वारणाय इदानीम् अन्यत् समाधानम् उच्यते। दोषः अपि वारणीयः वर्तते, अथ च प्राचां ग्रन्थः अपि संरक्षणीयः वर्तते। आद्गुणः इत्यस्यैव अपवादः वृद्धिरेचि इति शास्त्रं यथा स्यात् तदर्थमपि यत्नः करणीयः वर्तते। तर्हि यदि द्वितीय संबंध घटक वैशिष्ट्य नियामकतया स्वाश्रय विषयता अव्याप्य विषयत्वावृत्तित्वं यदि न निविष्यते चेत्
प्राचाम ग्रंथ संगतिः भवति आद्गुणः इत्यस्यैव अपवादः वृद्धिरेति रेचि इति शास्त्रं भवति इति उभयत्र व्यवस्था जाता। केवलम् एकत्र दोषः वर्तते, राजन्यः इत्यत्र नकार लोपापत्ति रूपः दोषः अवशिष्टः वर्तते। तस्य दोषस्य समाधानाय उच्यते यत् उत्तरपदत्वे चापदादि विधौ इति वार्तिकं नलुंतांगस्य इति सूत्र भाष्ये भगवता भाष्यकृता पठितम्। किमर्थं तर्हि अस्य वार्तिकस्य अनेकानि प्रयोजनानि निरूपितानि। दधि सेचौ इत्यत्र अंतर्वर्तनीं विभक्तिमादाय सेच घटक चकारस्य चोः कु इति सूत्रेण कुत्वं प्राप्तं वर्तते। तस्य कुत्वस्य वारणाय उत्तरपदत्वे चापदादि विधौ इति वार्तिकम् आरब्धम्। वार्तिकस्य कः अर्थः? पदादि विधि भिन्न विधौ उत्तर पदस्य पदत्वे कर्तव्ये उत्तर पदस्य पदत्वे कर्तव्ये प्रत्यय लोपे प्रत्यय लक्षणम इति सूत्रम न प्रवर्तते। पदादि विधि भिन्न विधौ उत्तर पदस्य पदत्वे कर्तव्ये प्रत्यय लोपे प्रत्यय लक्षणम इति सूत्रम न प्रवर्तते। उत्तर पदस्य पदत्वे कर्तव्ये प्रत्यय लोपे प्रत्यय लक्षणम इति सूत्रम न प्रवर्तते अपदादि विधौ। दधि सेचौ इत्यत्र उत्तर पदम वर्तते सेचिति, तस्य पदत्वं कथं प्राप्तमासीत्? प्रत्यय लोपे प्रत्यय लक्षणम इति सूत्रेण समासार्थां विभक्तिम् आदाय सेच इत्यस्य समासार्थं या विभक्ति स्वीकृता आसीत् खलु, तां विभक्तिमादाय सेच इत्यस्य पदत्वं प्राप्तमासीत्। इदानीं यदा उत्तरपदत्वे चापदादि विधौ इति वार्तिकं प्रणीयते तदानीम् उत्तरपदस्य सेच इत्यस्य पदत्वे कर्तव्ये प्रत्यय लोपे प्रत्यय लक्षणम् इति वार्तिकं न प्रवर्तते। एवं खलु? न प्रवर्तते चेत् अत्र सेच इत्यस्य पद संज्ञा न भवति। अतः चकारस्य पदान्तत्वाभावेन चोः कु इति सूत्रेण कुत्वं न भवति। एवं खलु? अपदादि विधौ इति पर्युदासात् यदा पदादि विधिः भवति, पदादि विधिः विवक्षितो भवति, तदानीं तु पदत्वं भवति। अपदादि विधौ इत्यस्य पदादि विधि भिन्न विधौ, पदादि विधि भिन्न विधौ, पदादि विधि भिन्न विधिः पदान्त विधिः अथ च यह मध्ये कश्चन वर्णः अथवा किमपि उद्देश्यं भवति तर्हि तद पदान्त विधि एवं च उपपदान्त विधि, पदान्त विधिः उपपदान्त विधिः। उपपदान्त विधि इत्युक्ते यथा उपान्त्यं भवति खलु, अन्त्यस्य समीपे उपान्त्यं भवति खलु, तर्हि पदान्तस्य समीपे उपपदान्तं। तर्हि पदादि विधि भिन्न विधिः इत्यनेन पदान्त्य विधिः अथ च उपपदान्त विधिः अनयोः विध्योः संग्रहः भवति। तथा च चोः कु इति सूत्रेण विधीयमानः उत्वादेशः पदान्त विधिः वर्तते। दधि सेचौ इत्यत्र आदेश प्रत्यययोः इति सूत्रेण सकारस्य सत्वमपि प्राप्तं भवति। तत् सत्वं निषेधव्यं वर्तते सात्पदाद्योः इति सूत्रेण। तस्मात् सात्पदाद्योः इति सूत्रस्य प्रवृत्त्यर्थं सेच इत्यस्य पद संज्ञा वक्तव्या, तदा एव पदादित्वं दन्त्यसकारस्य भविष्यति। अतः
पदादेः सकारस्य सात् प्रत्ययावयवस्य सकारस्य च मूर्धन्यादेशो न भवति इत्यर्थकेन सात् पदाद्योः इति सूत्रेण निषेधः स्यात्। अत्र सात् पदाद्योः इति सूत्रेण विधीयमानः सत्वनिषेधः पदादि विधि वर्तते। पदादि विधि इत्युक्ते पदस्य यः आद्यावयवः तद उद्देश्यक विधिः पदादि विधिः वर्तते। अतः पदादि विधौ पद संज्ञा यथा स्यात् तदर्थं वार्तिके अपदादि विधौ इति उक्तम्। सामान्यतया उत्तर पदस्य पदत्वे कर्तव्ये प्रत्ययलोपे प्रत्ययलक्षणं न, तर्हि यथा पदान्ति विधौ प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य निषेधः भवति तद्वत् पदादि विधौ अपि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य निषेधः स्यात्। एवमेव यत्र कश्चन मध्यभागः भवति तम उद्दिश्य अपि यदि किंचित कार्यं प्राप्तमस्ति तत्रापि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य निषेधः स्यात्। कुत्र प्राप्तमस्ति इति अहं वक्ष्यामि। इति वार्तिकम् आरब्धम्, किन्तु एतत् वार्तिकस्वीकारे उत्तर पदे अनेकानि विशेषणानि तत्तत् स्थले दोषवारणाय दातव्यानि भवन्ति। अथ च उत्तर पदत्वे चापदादि विधौ इति वार्तिक स्वीकारानन्तरं भगवान् भाष्यकारः अस्मिन्नेव सूत्रे भाष्ये उत्तर पदत्वे च पदादि विधौ इदमपि वार्तिकं स्वीकृतवान् अस्ति। इदानीम् अस्य वार्तिकस्य अन्यान्यपि प्रयोजनानि वर्तन्ते। परमदण्डिनौ इत्यत्र नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रेण ngमुड्वारणम्। परमश्चासौ दण्डी च इति परम दण्डी तौ परमदण्डिनौ। परमदण्डिनौ इत्यत्र अंतरवर्तिनीं विभक्तिमाश्रित्य दण्डिन् इत्यस्य पदसंज्ञा प्राप्ता। पदसंज्ञा यदि भवति तदा हरस्वात् परो योगं तदन्तं यत्पदं तस्मात् परस्य अचः नित्यं ngमुडागमः इत्यर्थकेन नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रेण ngमुडागमः प्राप्तः वर्तते। परम दण्डिन् औ इति स्थितिः वर्तते। हरस्वं वर्तते दण्डिन शब्दावयव डकारोत्तरवर्ती इकारः, तस्मात् परः ngम पदबोध्यः नकारः, तदन्तं पदं दण्डिनिति, तस्मात् परस्य अच पदबोध्यस्य औकारस्य नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रेण ngमुडागमः प्राप्तः। एवं खलु अस्य ngमुडागमस्य वारणाय प्राचीनैः भट्टोजि दीक्षितैः उत्तरपदत्वे चापदादि विधौ इति वार्तिकस्य अत्र प्रवृत्तिः कारिता वर्तते। उत्तरपदस्य दण्डिन् इत्यस्य पदत्वे कर्तव्ये प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं न प्रवर्तते। तस्मात् अत्र दण्डिन् इत्यस्य पदत्वाभावेन नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रेण ngमुडागमः न भवति। अत्र च प्रमाणं वर्तते प्रकृतसूत्रस्थं भाष्यमेव, यतोहि भाष्ये तेन निषेधेन सिद्धम् इति उक्तं। तेन निषेधेन सिद्धं शेखरेपि एवम् अस्ति खलु। नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रस्य व्याख्यानावसरे प्राचीनानां मतं यदा नागेशभट्टैः उपपादितं तदानीम् अत्र अतएव तेन निषेधेन सिद्धम् इति भाष्यमपि संगच्छते इति प्राचीनाः वदन्ति। तेन निषेधेन, तेन इत्युक्ते उत्तरपदत्वे चापदादि विधौ इति वार्तिकेन निषेधेन परमदण्डिनौ
दधिस्ये चौ इत्यादौ ngमुडागमाभावः कुत्वाभावश्च सिद्धः इति भाष्यकारस्य आशयः। इदानीं नागेशभट्टैः परमदण्डिनौ इत्यत्र ngमुडागम अभाव साधनाय उत्तरपदत्वे चापदादि विधौ इत्यस्य वार्तिकस्य प्रवृत्तिः न कार्यते, अपितु ऊञ्च पदे इत्यस्मात् सूत्रात् पदे इत्यस्य अनुवृत्तिः अत्र सूत्रे नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रे क्रियते। एवञ्च पदे अचि अस्ति खलु, तर्हि ऊञ्च पदे इत्यस्मात् सूत्रात् अनुवर्तमान पदे इत्यस्य विशेष्यत्वं वर्तते, अचि इत्यस्य विशेषणत्वं वर्तते। एवञ्च तदन्त विधि प्राप्तमपि तदन्ति विधिं बाधित्वा तदादि विधिः भवति। तथा च यस्मिन् विधिस्तदादि बल ग्रहणे यत्र अलबोधक पदम अलबोधकं सप्तम्यन्तं पदम विशेषणं भवति, तत्र तदन्त विधिं बाधित्वा तदादि विधिः भवति। यस्मिन् विधिस्तदादा बल ग्रहणे इत्यनया परिभाषया तदादि विधिः भवति। तथा सति अत्र अचि पदे उभयत्रापि या सप्तमी वर्तते सा सप्तमी षष्ठ्यर्थे वर्तते। षष्ठ्यर्थे सप्तमी, बहुत्र षष्ठ्यर्थे सप्तमी अस्ति खलु। डः सिठुट् डात् परस्य सस्य धुडागमः स्यात्। सी इत्यत्र षष्ठ्यर्थे सप्तमी वर्तते। तद्वत् ऊञ्च पदे अस्मिन् सूत्रे अस्मात् सूत्रात् पदे इत्यस्य या अनुवृत्तिः वर्तते, अथ च नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रे अचि इत्यत्र या सप्तमी वर्तते, सा सप्तमी षष्ठ्यर्थे वर्तते। तथा सति सूत्रस्य अर्थः भवति हरस्वात् परो योगं तदन्तं यत्पदं तस्मात् परस्य अजादिपदस्य ngमुडागमः। एवं खलु। तर्हि अत्र उत्तरपदत्वे चापदादि विधौ इति वार्तिकेन प्रत्यय लोपे प्रत्यय लक्षणम् इति सूत्रस्य निषेधः मास्तु। दण्डिनित्यस्य भवतु पद संज्ञा, किन्तु औकारस्य औ प्रत्ययस्य अजादिपदत्वाभावेन नमो हरस्वादचि ngमुट् नित्यम् इति सूत्रेण अत्र ngमुडागमः भवितुं नार्हति। एवं खलु। अत्र प्राचीनैः उत्तरपदत्वे चापदादि विधौ इति वार्तिकेन दण्डिनित्यस्य पदसंज्ञां निषिध्य ngमुडागम भावः साधितः। तत् नागेशभट्टेभ्यः न रोचते। कुतः इति चेत् मासकुम्भवापेन इत्यत्र पदव्यवायेपि इति सूत्रेण अणत्वसिद्ध्यर्थम् उत्तरपदं कीदृशं ग्राह्यं वर्तते? उत्तरपदं कार्यत्व विशिष्टमेव उत्तरपदं ग्राह्यम् अस्ति। उत्तरपदस्य कार्यत्वे एव उत्तरपदत्वे चापदादि विधौ इत्यस्य वार्तिकस्य प्रवृत्तिः। यत्र उत्तरपदस्य कार्यत्वं भवति तत्रैव उत्तरपदत्वे चापद। अयं विषयः पूर्वतः न ज्ञातः वर्तते किम्? उत्तरपदत्वे नास्ति। ओहो, न यदि यतोहि अयम् एकः स्वतन्त्र विषयः। उत्तरपदत्वे अयं विषयः स्वतन्त्र विषयः वर्तते। संक्षेपतः मया कथ्यते। मम एवम् आशयः अस्ति, भवन्तः जानन्तः सन्ति, अतः केवलं स्मरणं कारयित्वा तदनन्तरम् अग्रे गच्छामि। यदि न बुद्धः वर्तते चेत् किञ्चित् सरलया भाषया बोधयिष्यामि। एतत् न जातमस्ति। एवमस्ति, मासानां कुम्भः
मासकुंभः, मासकुंभस्य बापः मासकुंभबापः एवं खलु। षष्ठी तत्पुरुष समासोत्तरं षष्ठी तत्पुरुष समासः अत्र वर्तते। तेन मासकुंभबापेन, अत्र मासकुंभबापेन इत्यत्र प्रातिपदिकांत नुम विभक्तिषु च इति सूत्रेण मूर्धन्य शकारात् परस्य विभक्तिस्थस्य नस्य अणत्वं प्राप्तं वर्तते। मासकुंभबापेन नकारः विभक्तिस्थः वर्तते न वा, शकारात् परत्व विशिष्टः वर्तते न वा, अतः मासकुंभबापेन इत्यत्र प्रातिपदिकांत नुम विभक्तिषु च इति सूत्रेण अणत्वं प्राप्तमस्ति। तस्य अणत्वस्य निषेधः पदव्यवायेपि इति सूत्रेण कर्तव्यः वर्तते। पदव्यवायेपि इति सूत्रस्य कः अर्थः? यत्र निमित्त निमित्तिनोर्मध्ये पदस्य व्यवधानं भवति तत्र प्रातिपदिकांत नुम विभक्तिषु च इति सूत्रेण अणत्वं न भवति। तर्हि अणत्वस्य निमित्तं वर्तते शकारः, निमित्ती वर्तते नकारः। तर्हि निमित्त निमित्तिनोर्मध्ये यत्र पदस्य व्यवधानं भवति तत्र पदव्यवायेपि इति सूत्रेण अणत्वं निषिध्यते। अत्र मासकुंभबापेन अत्र निमित्तं किमस्ति? शकारः, निमित्ती नकारः, तयोर्मध्ये कुंभ इति पदस्य व्यवधानम् अस्ति न वा? अतः मासकुंभबापेन इत्यत्र पदव्यवायेपि इति सूत्रेण अणत्वनिषेधः सिद्ध्यति। यदि सामान्यतया उत्तरपदत्वे चापदादिविधौ इति वार्तिकस्य सर्वत्र उत्तरपदस्य पदत्वे कर्तव्ये प्रत्ययलोपे प्रत्यय लक्षणम् इति सूत्रं न प्रवर्तते, अयमेव अर्थः स्यात्। तथा सति मासकुंभबापेन कुंभ पदव्यवायेपि इति सूत्रेण अणत्वाभावसिद्ध्यर्थं कुंभ इत्यस्य पदत्वं वक्तव्यं खलु। कुंभ इत्यस्य समासे पदसंज्ञा कथं भवितुमर्हति? प्रत्ययलोपे प्रत्यय लक्षणम् इति सूत्रेण लुप्यमान विभक्तिम् आदाय एवं खलु। मासानां कुंभः मासकुंभः। तर्हि प्रथम षष्ठी तत्पुरुष समासार्थं या विभक्ति सुविभक्ति आगता आसीत् तामेव सुविभक्तिम् आदाय कुंभ इत्यस्य पदसंज्ञा वक्तव्या खलु। तदा एव पदव्यवायेपि इति सूत्रेण अणत्वाभावः सिद्धो भविष्यति। तदेव न संभवति। कुतः? अत्र प्रथम यत् षष्ठी तत्पुरुष समासः वर्तते तस्य समासस्य उत्तरपदं कुंभ अस्ति न वा? तर्हि उत्तरपदस्य कुंभ इत्यस्य पदत्वे कर्तव्ये प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रं न प्रवर्तते। तथा सति कुंभ इत्यस्य पदसंज्ञा भविष्यति। न भविष्यति चेत् मासकुंभबापेन इत्यत्र पदव्यवायेपि इति सूत्रेण निमित्त निमित्तिनोर्मध्ये पदसंज्ञकस्य व्यवधायकस्य अभावात् अणत्वनिषेधः न स्यात्। तथा च मासकुंभबापेन इत्यत्र अणत्वं तर्हि किं स्यात्? अणत्वं स्यात्। अणत्वं तर्हि इष्ट प्रयोगस्य सिद्धिः न भवति खलु। अतः नागेशभट्टैः उच्यते उत्तरपदस्य कार्यत्वे एव प्रत्यासत्या उत्तरपदस्य कार्यत्वे एव अस्य वार्तिकस्य प्रवृत्तिः भवति। यदा उत्तरपदस्य कार्यत्वं भवति, कार्यत्वम् इत्यस्य अर्थः यस्य कार्यं भवति तत् कारी इति कथ्यते। तर्हि कार्यत्वं नाम विधि सूत्र घटक षष्ठ्यंत पद प्रयोज्य विषयताश्रय स्थानित्वं न। कारित्वम् इत्यस्य अर्थः
स्थानित्व न अपितु कारित्वम स्थानित्व न इति कुतः एवं उच्यते? यतोहि यत्र आगमः कर्तव्यः भवति, आगमः विधातव्यः वर्तते, तत्र स्थान्यादेश भावः न भवति खलु? स्थान्यादेश भावः भवति न भवति। अतः तादृश स्थलेपि कारित्वम् अस्माभिः वक्तव्यम् अस्ति। यदि स्थानित्वं कारित्वम् इत्यस्य अर्थः स्थानित्वं स्यात्, तथा सति आगमस्थले स्थानित्वरूप कारित्वस्य अभावात् तत्र वार्तिकस्य प्रवृत्तिः भवति न वा इति विचारः कर्तुं न शक्यते। तस्मात् कारित्वं नाम विधिशास्त्र घटक षष्ठ्यन्त पद प्रयोज्य विषयताश्रयत्वम्। अत्र विधिशास्त्रं वर्तते न पदव्यवायेपि इत्यत्र पदव्यवायेपि इति विधिशास्त्रं वर्तते। विधिशास्त्र घटक विधि अणत्व निषेध विधि अणत्व निषेधः विधीयते खलु? पदव्यवायेपि इति सूत्रेण अणत्व निषेधः विधीयते खलु? कस्य अणत्व निषेधः? विभक्तिस्थ नकारस्य अणत्व निषेधः। तर्हि विधिशास्त्रं वर्तते पदव्यवायेपि, विधिशास्त्र घटक षष्ठ्यन्तं पदं विभक्तिस्थस्य नस्य अणः न, तर्हि विभक्तिस्थस्य नस्य इति षष्ठ्यन्तं पदं। षष्ठ्यन्त पद प्रयोज्य विषयताश्रयत्वं वर्तते मासकुंभ बापेन। अत्र इनि वर्तते, मासकुंभ बापेन इने वर्तते कारित्वम्, इन घटक नकारे कारित्वं वर्तते, कुंभ इत्यत्र कारित्वं नास्ति। अतः उत्तरपद कारित्व विशिष्टस्य उत्तरपदस्य पदत्वे कर्तव्ये प्रत्ययलोपे प्रत्ययलक्षणम् इदं सूत्रं न प्रवर्तते। यत्र प्रवृत्तिः भवति अस्य वार्तिकस्य तत्र पश्यन्तु। दधि सेचौ इत्यत्र उत्तरपदं किम् अस्ति? सेच इति वर्तते। एवञ्च चोह्कु अस्य शास्त्रस्य कुत्र प्रवृत्तिः? झलि पदान्ते एवं खलु? तर्हि पदान्ते विद्यमानस्य चवर्गस्य कुत्वं भवति। तर्हि कारित्वम् उत्तरपदे अस्ति न वा? अस्ति। अतः तत्र अस्य वार्तिकस्य प्रवृत्तिः अर्थात् सेच इत्यस्य पदत्वे कर्तव्ये उत्तरपदत्वे च पदादि विधौ इति वार्तिकस्य प्रवृत्तिः भवति। किन्तु कुंभ इत्यस्य पदत्वे कर्तव्ये उत्तरपदत्वे च पदादि विधौ इति वार्तिकेन प्रत्ययलोपे प्रत्ययलक्षणमिति शास्त्रस्य निषेधः न भवति। यतोहि कुंभ इत्यस्य कारित्वं परम्परयापि न वर्तते। अस्ति कुंभ इत्यस्य कारित्वं परम्परयापि न वर्तते। सेच तत्र साक्षात् चवर्गस्य कारित्वेपि सेच इत्यस्य घटितत्व संबंधेन कारित्वाश्रय घटितत्व संबंधेन सेच इत्यस्य अस्ति कारित्वं। किन्तु अत्र तु विभक्तिस्थ नकारस्य अणत्वाभावः निषिध्यते खलु? तर्हि घटितत्व संबंधेन कस्य कारित्वं स्यात्? इन इत्यस्य कारित्वं स्यात्, न तु कुंभ इत्यस्य कारित्वं न संभवति। तस्मात् उत्तरपदस्य कुंभ इत्यस्य कथंचिदपि कारित्वं न वर्तते इति कृत्वा अत्र प्रवृत्तिः न भवति। परमदण्डिनौ इत्यत्र नमो हरस्वादचि ngमुट् नित्यं हरस्वात् परो योगं तदन्तं यत्परं तस्मात् परस्य अचः नित्यं ngमुडागमः। तर्हि ngमुड आगमनिष्ठ उद्देश्यता निरूपित अविधेयता निरूपित उद्देश्यताश्रयत्वं कुत्र वर्तते? अचि। अतः अचः कारित्वं वर्तते। दण्डिन् इत्यत्र नकारस्य दण्डिन् इति संपूर्णस्य पदस्य वा कारित्वं नास्ति। अतः उत्तरपदस्य दण्डिन् इत्यस्य कारित्वाभावादेव यथा मासकुंभवापेन इत्यत्र उत्तरपदत्वे च पदादिविधौ इति वार्तिकस्य न प्रवृत्तिः, तद्वत् परमदण्डिनौ इत्यत्रापि वार्तिकेन दण्डिन् इत्यस्य पदत्वे कर्तव्ये।
दण्डिन् इत्यस्य प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण लुप्यमान प्रत्ययमादाय पदत्वे कर्तव्ये उत्तरपदत्वे चापदादिविधौ इति वार्तिकेन निषेधः न भवितुमर्हति। अतएव इत्युक्ते अतः कारित्वनिवेशादेव मासकुम्भवापेन इत्यादौ अणत्वाभावः पदव्यवायेपि इति सूत्रेण सिद्धो भवति। तथा च नव्यानान्नये उञ्च पदे इत्यस्मात् सूत्रात् पदे इत्यस्य अनुवृत्तिं कृत्वा परमदण्डिनौ इत्यत्र नमुडागमाभावः साधितः वर्तते। प्राचीनैः इत्युक्ते भट्टोजिदीक्षितैस्तु उत्तरपदत्वे चापदादिविधौ इति वार्तिकेन दण्डिन् इत्यस्य पदसंज्ञां निषिध्य नमुडागमाभावः साधितः इति लघुशब्देन्दुशेखरे मूलग्रन्थे यः विषयः वर्तते सः विषयः प्रतिपादितः। किन्तु एवं रीत्या उत्तरपदत्वे चापदादिविधौ इति वार्तिकस्य प्रवृत्तिः क्रियते चेत् उत्तरपदे यथा कारित्वनिवेशः कृतः तद्वत् उत्तरपदे मध्यमपदत्वानाक्रान्तत्व विशेषणमपि दातव्यं भवति। अन्यथा पूर्वदण्डिप्रियः इति प्रयोगस्य सिद्धिः न स्यात्। पूर्वः दण्डिः प्रियो यस्य त्रिपद बहुव्रीहौ पूर्वः दण्डिः प्रियः यस्य अस्ति खलु पूर्वदण्डी प्रियः। अत्र पूर्वसु दण्डिसु प्रियसु इति स्थिते अनेकमन्य पदार्थे इति सूत्रेण समासीकृते समासत्वात् प्रातिपदिक संज्ञा सुपिलुकी पूर्वदण्डिन् प्रिय इति जाते। अत्र दण्डिन् इत्यत्र न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः कर्तव्यः वर्तते। स च न स्यात्। यतोहि पूर्वदण्डी प्रियः इत्यत्र उत्तरपदे परतः पूर्वदण्डी इत्यस्य तद्धितार्थोत्तरपद समाहारे च इति सूत्रेण तत्पुरुष समासः अस्ति न वा? यतोहि यत्र त्रिपद बहुव्रीहि भवति तत्र यदि दिग्वाचक शब्दः संख्यावाचक शब्दश्च यदि पूर्वम् अस्ति चेत् तद्धितार्थोत्तरपद समाहारे च दिक् संख्ये संज्ञायाम् इत्यस्मात् सूत्रात् दिक् संख्ये इति इत्यस्य पदस्य अनुवृत्तिः वर्तते तद्धितार्थोत्तरपद समाहारे च इति सूत्रे। अतः अत्र पूर्वदण्डी इत्यस्य तद्धितार्थोत्तरपद समाहारे च इति सूत्रेण समासः वर्तते। तर्हि तत्पुरुष समासीय उत्तरपदत्वम् अत्र अस्ति न वा? दण्डिन् इत्यत्र अस्ति न वा? अस्ति। तर्हि दण्डिन् इत्यस्य तस्य कारित्वमपि वर्तते। यतोहि न लोपः प्रातिपदिकान्तस्य इति सूत्रेण कस्य नकारस्य लोपः क्रियते? प्रकृतस्थले दण्डिन् इति शब्दावयवस्य नकारस्य। प्रलय आज तो चपे हो भाई, तो बहुत समझ रहा है। जल पी लो, थोड़ा जल पी लो। आज बोतल नहीं लाए। तर्हि दण्डिन् इत्यत्र न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपः करणीयः वर्तते। अतः दण्डिन् इत्यस्य उत्तरपदत्वम् अस्ति। एवञ्च कारित्व विशिष्टस्य उत्तरपदस्य दण्डिन् इत्यस्य पदत्वे कर्तव्ये प्रत्यय लोपे प्रत्यय लक्षणमिति सूत्रं न प्रवर्तते। इत्यर्थकेन उत्तरपदत्वे चापदादिविधौ इति वार्तिकेन दण्डिन् इत्यस्य पदसंज्ञायाः निषेधात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः न स्यात्। एवं खलु? यदि नकारलोपः न स्यात् तथा सति पूर्वदण्डी प्रियः इति इष्टरूपस्य सिद्धिः न स्यात्। एतद् दोषवारणाय उत्तरपदत्वे मध्यमपदत्वानाक्रान्तत्वमपि विशेषणं दातव्यम्। तर्हि उत्तरपदं कीदृशम् अपेक्षते? कारित्वविशिष्टं मध्यमपदत्वानाक्रान्तञ्च। अत्र पूर्वदण्डी प्रियः इत्यत्र यः दण्डिन् शब्दः वर्तते तत्तु उत्तरपदम् अस्ति, किन्तु मध्यम
पदत्व आक्रांतमेव वर्तते, मध्यम पदत्वानाक्रांतं नास्ति। एवं खलु? तर्हि मध्यम पदत्वानाक्रांतं नास्ति चेत् वार्तिकस्य प्रवृत्तिः अत्र न भवति, न लोपः भविष्यति। तर्हि पूर्वदण्डि प्रियः इत्यत्र दण्डिन शब्दावयव नकारस्य लोप सिद्ध्यर्थम उत्तरपदे किं विशेषणं दातव्यम्? मध्यम पदत्वाना क्रांतत्वं विशेषणं दातव्यम्। अत्र यदि विशेषणं दीयते तदापि पंचगव धनम इति प्रयोगस्य सिद्धि न स्यात्। यतो हि पंचानां गवां पंच गावः धनम यस्य असौ पंचगव धनः। अत्रापि घन रूप उत्तर पदे परतः पंच जस गो जस इत्यनयोः तद्धितार्थोत्तर पद समाहारे च इति सूत्रेण समासं कृत्वा पंच गो धन इति जाते गोन्तात् तत्पुरुषात् तत् स्यात् इत्यर्थकेन गोरतद्धित लुकी इति सूत्रेण टच प्रत्यय कृते पंच गो टच धन इति जाते अनुबंध लोपे पंच गो अधन इति जाते अत्र अवंगादेशे कृते पंचगव धन इति जाते प्रातिपदिक कार्ये पंचगव धनः इति रूपं सिद्ध्यति। किंतु यथा दण्डिन शब्दः मध्यम पदत्वाक्रान्तः आसीत् अतः तस्य पदसंज्ञायाः निषेधः न भवति स्म, तदवत् अत्रापि गो शब्दः मध्यम पदत्वाक्रान्तः अस्ति न वा? अस्ति खलु? अतः तस्यापि पदसंज्ञायाः निषेधः न स्यात्। पदसंज्ञा स्यात् प्रत्यय लोपे प्रत्यय लक्षणम् इति सूत्रेण लुप्यमान जस् विभक्तिमादाय गो शब्दस्य पदसंज्ञा स्यात्। तर्हि पदसंज्ञायां सर्वत्र विभाषा गोः लोके वेदे चैङन्तस्य स्यात् पदान्ते। तर्हि पदान्ते विद्यमानः गो शब्दः अस्ति न वा? तर्हि अत्र विकल्पेन प्रकृतिभावः पंचगव धनः इति प्रयोगस्य सिद्धिस्तु भवति, किन्तु यः प्रयोगः न नेष्यते पंच गो अधन इति प्रयोगः नेष्यते, तस्य प्रयोगस्यापि इदानीम् आपत्ति स्यात्। तदर्थं मध्यम पदत्वमपि परिष्करणीयम्। एवं खलु? एवमेव अग्रे गत्वा वृत्ति चर्मावयवत्वमपि परिष्करणीयं भवति। एवञ्च आर्द्रगोमयेन अत्र अतद्धित इति वक्तव्यमस्ति खलु? आर्द्रगोमयेन अतद्धित इति वक्तव्यम् इति वार्तिकं वर्तते। अत्र आर्द्रगोमयेन अत्र केन सूत्रेण णत्वं प्राप्तं भवति? न पदे परतः अस्तु अहं वदामि। उञ्च अनै पदव्यवायेपि इति सूत्रे पदव्यवाये इत्यत्र कः समासः? पदे परतः यः व्यवायः इति पदव्यवायः अथवा पदेन व्यवायः पदव्यवायः। षष्ठी तत्पुरुष समासः अथवा पदव्यवायेपि इत्यनेनैव णत्वम्। आर्द्रगोमयेन इत्यत्र णत्वाभावः पदव्यवायेन इति सूत्रेण प्राप्तः खलु? णत्वस्य निषेधः प्राप्तः वर्तते।
तत्र भगवान भाष्यकारः पदव्यवायेऽपि इत्यत्र पदेन व्यवायः पदव्यवायः अथवा पदे परतः यः व्यवायः इति पदव्यवायः इति द्विधा समासः स्वीकृतः। एवञ्च पदे परतः यः व्यवायः इति विग्रहं स्वीकृत्य अतद्धित इति वक्तव्यम् इति वार्तिकस्य प्रत्याख्यानं कृतम्। अतद्धित इति वक्तव्यम् इति वार्तिकस्य प्रणयनं कथम् आसीत्? यदि अतद्धित इति वक्तव्यम् इति वार्तिकं न प्रणीयते तथा सति आर्द्रगोमयेन अत्रापि पदव्यवायेऽपि इति सूत्रेण अणत्वनिषेधः स्यात्। यतो हि आर्द्रगोमयेन आर्द्रञ्च तत् गोमयञ्च इति आर्द्रगोमयम् तेन आर्द्रगोमयेन अत्र आर्द्र इत्यत्र यः रेफः वर्तते एवञ्च मयेन इत्यत्र यः विभक्तिस्थनकारः वर्तते तयोर्मध्ये गोमय इति पदस्य व्यवधानम् अस्ति न वा? अस्ति चेत् पदव्यवायेऽपि इति सूत्रेण अत्र णत्वं निषिद्धं स्यात्। तथा सति आर्द्रगोमयेन शुष्कगोमयेन इत्यादौ णत्वं न सेत्स्यति। तदर्थं वार्तिकृता वार्तिकम् उक्तम् अतद्धित इति वक्तव्यम्। अर्थात् तद्धित संज्ञक प्रत्यय परतः यत् पदं तद् भिन्नमेव अत्र ग्राह्यम्। अत्र तु गोमय इत्यत्र गोर् विकारः गोमयम् मयट् प्रत्ययः वर्तते खलु, तर्हि मयट् प्रत्ययः अपि गो शब्दात् भवति। तर्हि अत्र पदं कीदृशं ग्राह्यं वर्तते? अतद्धित इति वक्तव्यम्। यस्मात् पदात् परः तद्धित प्रत्ययः न भवेत् तादृशं पदं वक्तव्यं वर्तते। तर्हि अत्र पदव्यवायेऽपि इति सूत्रघटक पद शब्देन गो शब्दस्य ग्रहणं कर्तुं न शक्यते, यतो हि तत्पदं तद्धित परम् एव वर्तते, अतद्धित परं नास्ति। तस्मात् अत्र णत्वनिषेधः न भवति इति आपादितम्। एवञ्च पदव्यवायेऽपि इति सूत्रे पदे परतः यः व्यवायः इति सप्तमी तत्पुरुष समासः स्वीकृतः वर्तते। इदानीं उत्तर पदत्वे चापदादि विधौ इति वार्तिकस्य मध्यम पदत्वानाक्रान्तत्वं वृत्तिचर्मावयवत्वं यदि परिष्कृतं गृह्यते तथा सति प्रत्याख्यान वार्तिक सत्व पक्षयोः फलभेदस्य अतः तत्र फलैक्य प्रत्याख्यानं न तु फलभेदे वार्तिक सत्व पक्षे आर्द्रगोमयेन इत्यत्र अणत्वनिषेधः न भवति। वार्तिक प्रत्याख्यान पक्षे अणत्वनिषेधः यदि प्राप्त स्यात् तथा सति सप्तमी तत्पुरुष समासेऽपि तथा सति प्रत्याख्यान वार्तिक सत्व पक्षयोः फलभेदः आपद्येत। इदं कदा भवति? यदा मध्यम पदत्वं वृत्तिचर्मावयवत्वं च परिष्कृतं गृह्यते तदा। परिष्कृतं न गृह्यते चेत् पंचगवधनः इत्यत्र सर्वत्र विभाषा गो इति सूत्रेण प्रकृति भावस्य आपत्तिः विकल्पेन प्रकृति भावस्य आपत्तिः तद्दोष वारणाय यदि परिष्कृतं गृह्यते चेत् ऊच पदे इति सूत्रस्थ अतद्धित इति वक्तव्यम् इति वार्तिक प्रत्याख्यान पर भाष्या संगतिः एतत् सर्वं मनसि निधाय इदं वार्तिकमेव भाष्ये प्रत्याख्यातम्। तर्हि प्रत्याख्यान प्रकारः कः वर्तते? तर्हि स्वादिषु सर्वनाम स्थानेषु यचिभम् इति सूत्रस्य योग विभागः कृतः। स्वादिषु इति एकः योगः एवञ्च असर्वनाम स्थाने ययचि इति द्वितीयः योगः, भम् इति तृतीयः योगः। एवञ्च तृतीय योगे सुप् इत्यस्य अनुवृत्तिं कृत्वा यादि अजादि प्रत्यये परतः यत् पूर्वं
तस्य भसंज्ञा भवति, मध्ये यत् सुबन्तं तस्यापि भसंज्ञा भवति। तर्हि योग विभाग पक्षे भम इति यत् तृतीयः योगः वर्तते, तेन योगेन स्वादिस्त्व सर्वनाम स्थानेषु इति सूत्रेण या पदसंज्ञा प्राप्ता आसीत् तस्याः पदसंज्ञायाः अपि निषेधः भवति। अथ च सुप्तिङन्तं पदम् इति सूत्रेण या पदसंज्ञा प्राप्ता आसीत् तस्याः पदसंज्ञायाः अपि निषेधः भवति। तर्हि वार्तिक प्रत्याख्यान पक्षे भम इत्यनेन यचि भम इति अवगन्तव्यम्। यचि भम इति सूत्रे सुप् इत्यस्य अनुवृत्त्या सुबन्तस्यापि पदसंज्ञा भवति न वा? अतः इदानीं यचि भम इति सूत्रं सुप्तिङन्तं पदम् इति सूत्रेण बाधयितुं न शक्यते, यतोहि यचि भम इदमेव सूत्रं सुप्तिङन्तं पदम् इति सूत्रं बाधते। राजन्यः इत्यत्र राजन् इत्यस्य सुबन्तत्वं वर्तते। तर्हि यादि प्रत्यये परतः सुपरहितस्य सुबुद्धिरहितस्य राजन् इत्यस्य स्वादिस्वसर्वनाम स्थानेषु इति सूत्रेण प्राप्तं पदत्वमपि यचिभम इत्यनेन निषिध्यते। यदा अंतर्वर्तनीं विभक्तिम् आश्रित्य राजन् इत्यस्य सुबन्तत्वं सम्पाद्य सुप्तिङन्तं पदम् इति सूत्रेण यत् पदत्वं प्राप्तं वर्तते तदपि पदत्वं यचिभम इति शास्त्रेण निषिध्यते। तर्हि पूर्वं भम भवति, पूर्वं यदि सुबन्तं तदपि भसंज्ञकं भवति। यचिभम इत्यस्य सूत्रस्य अर्थः यादि अजादि प्रत्यये परतः पूर्वं भसंज्ञकं भवति, पूर्वं यदि सुबन्तं वर्तते तदपि भसंज्ञकं भवति। तर्हि राजन् इत्यस्य स्वादिस्व सर्वनाम स्थानेषु इत्यनेनापि पदसंज्ञा न भवितुमर्हति। अथ च अंतर्वर्तिनीं विभक्तिम् आश्रित्य सुप्तिङन्तं पदम् इत्यनेनापि पदसंज्ञा भवितुं न अर्हति। तस्मात् राजन् इत्यत्र न लोपस्यापत्तिः न वर्तते। इदानीम् अचिभम इति सूत्रम् अपवादत्वात् सुप्तिङन्तं पदम् इति सूत्रस्य बाधकं मास्तु, किन्तु यदा उत्तरपदत्वे चापदादि विधौ इति सूत्रस्य इति वार्तिकस्य प्रत्याख्यानाय योग विभागः आश्रितः भाष्यारूढ़ः योग विभागः आश्रितः, तदानीं तु यचिभम इत्यनेन सुप्तिङन्तं पदम् इत्यस्य बाधः भवति न वा? भवितुं शक्नोति। तस्मात् अपवादत्वेन सुप्तिङन्तं पदम् इत्यस्य यचिभम इति सूत्रेण अबाधकत्वेपि योग विभाग पक्षे सुप्तिङन्तं पदम् इत्येतत् बाधकत्वस्य अचिभम यचिभम इत्यनेन दुर्वारत्वात्। अतः अपवादत्वात् बाध्यबाधक भावः न भवति चेत् मास्तु, तद्व्यक्तित्वेन बाध्यबाधक भावः अस्तु। तथा च सुप्तिङन्तं पदम् इत्यस्य यचिभम इति सूत्रम् अपवादत्वात् बाधकं न भवति। स्वादिषु सर्वनाम स्थानेषु इत्यस्यैव बाधकं, किन्तु तावतापि राजन्यः इत्यत्र दोषः न वर्तते, यतोहि योग विभाग पक्षे यचिभम इति सूत्रे सुप् इत्यस्य अनुवृत्त्या सुबन्तस्यापि यादि अजादि प्रत्यये परतः भसंज्ञा विधानेन राजन् इत्यस्य भसंज्ञा भविष्यति। न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः न वर्तते। स्वव्यापकता वच्छेदका व्यापकत्वेति द्वितीय संबंध स्थाने स्वव्यापकत्व स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व उभय संबंधेन स्वव्यापकता वच्छेदक विशिष्ट भिन्नत्वम् इत्यस्य निवेशेन उक्तान्यतरत्वस्य स्वव्यापकता वच्छेदक स्वादिषु इति शास्त्रीय विषयता वृत्ति तद् व्यक्तित्व व्यापकत्वेपि
तत्तद्व्यक्तित्वाश्रय विषयता भाववती रामः इति सुबन्ते सुप्तिङन्तमिति शास्त्रीय विषयतायाः सत्त्वेन तस्याः व्याप्यत्वाभावात् स्वाश्रय विषयता अव्याप्य विषयता अवृत्तित्व रूप द्वितीय संबंधाभावेन एकसत्त्वेपि द्वयं नास्ति इति न्यायेन उभयसम्बन्धेन स्वविशिष्ट भिन्नत्वस्य सत्त्वेन उभयशास्त्रबाधकत्वस्य सुवचत्वात् उत्तरपदत्वे च इत्यस्य प्रत्याख्याने यचिभम् इत्यस्य यचिभम् इत्यत्र सुबिति अनुवृत्त्या सुबन्तस्य भसंज्ञा विधानेन स्वातन्त्र्येण यचिभम् इत्यस्य सुप्तिङन्तमित्येतद् बाधकत्वस्य दुर्वारत्वाच्च स्वातन्त्र्येण यचिभमिति सूत्रं सुप्तिङन्तं पदमिति सूत्रस्य यादि अजादि प्रत्यये परतः स्वातन्त्र्येण बाधकं वर्तते। अतः राजन्यः इत्यत्र यकारादि प्रत्ययः अस्ति खलु, स कप् प्रत्ययावधि सुमध्ये अपि अस्ति। एवं यादि प्रत्ययावधि यकार प्रत्यये परतः राजन् इति सुबन्तस्यापि पदसंज्ञा भविष्यति। एवं खलु, तस्मात् न लोपः न पदसंज्ञा न भविष्यति, भसंज्ञा भविष्यति। तथा सति न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्तिः भवति। जोर से बोला, न भविष्यति, अतः न दोषः। एवं खलु। किन्तु इदानीं मध्ये एतत् सर्वं प्रतिपादिते एतस्मिन् सर्वे प्रतिपादिते सत्यपि एकत्र क्लेशः आगतः। कुत्र? अचिररितः। इदं सूत्रमस्ति खलु, इदं सूत्रम् अचिररितः जसि च ऋत्योङि सर्वनामस्थानयोः अथ च ऋत उत् इति सूत्रत्रयस्यापि बाधकः वर्तते। एवं आचार्यः अचिररितः इति सूत्रं गुण अकसवर्णे दीर्घ इत्यस्यापि अस्ति खलु, नहीं, प्रथमयोः पूर्वसवर्ण इत्यस्यापि स्यात्। जसि च प्रथमयोः पूर्वसवर्णः अथ च ऋत उत् ऋतोङि सर्वनामस्थानयोः, तदेव गुण दीर्घ उत्वानामपवादः। तर्हि गुणस्तु जसि च ऋतोङि सर्वनामस्थानयोः इति आभ्यां सूत्राभ्यां गुणः प्राप्तः। गुण दीर्घ, दीर्घः अकसवर्णे दीर्घः अथ च प्रथमयोः पूर्वसवर्णः। एवं खलु। तर्हि प्रथमयोः पूर्वसवर्णः इति सूत्रेण दीर्घः प्राप्तः। तर्हि जसि च ऋतोङि सर्वनामस्थानयोः प्रथमयोः पूर्वसवर्णः एवञ्च ऋत उत् इति 1 2 3 4 सूत्र चतुष्टयस्यापि बाधकं सूत्रं वर्तते अचिररितः। कुत्र कुत्र कथं बाध्य बाधक भावः भवति? तिसृ शब्दात् जस् विभक्तौ तिसृ जस् इति स्थिते अनुबंध लोपे तिसृ अस् इति स्थिते अत्र इको यणचि इति सूत्रेण यणादेशः प्राप्तः। अथ च प्रथमयोः पूर्वसवर्णः इति सूत्रेण पूर्वसवर्ण दीर्घ एकादेशः प्राप्तः। अथ च जसि च इति सूत्रेण गुणः प्राप्तः। ह्रस्वान्ताङ्गस्य गुणः स्यात् जसि। अत्र अचिररितः इति सूत्रेण रेफादेशः विधीयते। अजादौ प्रत्यये परतः तिसृ चतस्र शब्दयोः रेफान्तादेशः स्यात्। तर्हि तिसृ इत्यत्र ऋकारस्य स्थाने रेफान्तादेशः अचिररितः इति सूत्रेण। तर्हि तिस्र अस् इति जाते वर्ण सम्मेलने ऋत्व विसर्गे तिस्रः इति रूपं भवति। तर्हि अत्र अचिररितः इति सूत्रं प्रथमयोः पूर्वसवर्णः जसि च इको यणचि एवं खलु। तर्हि इको यणचि इति सूत्रेण यणादेशः प्राप्तः।
तम प्रबाध्य परत्वात् जसि च इति सूत्रेण गुणः प्राप्तः तदपि तमपि गुणं प्रबाध्य अचिररितः इति सूत्रेण अपवादत्वात् रेफादेशः विधीयते। अन्यथा इको यणचि इति सूत्रेणैव रेफादेशः सिद्धः आसीत् खलु, तर्हि अचिररितः इति सूत्रेण रेफादेश विधानं किमर्थम्? यतोहि इको यणचि इति सूत्रेण प्राप्तमपि यणादेशं परत्वात् बाधित्वा जसि च इति सूत्रेण गुणः स्यात्। गुणमपि बाधित्वा अपवादत्वात् अचिररितः इति सूत्रेण रेफादेश विधानार्थम् अचिररितः इति सूत्रे त्रिचतुरोः स्त्रियां तिस्री चतस्री त्रिचतुरोः इत्यस्य त्रिचतुरोः स्त्रियां तिस्री चतस्री इत्यस्मात् सूत्रात् तिस्री चतस्री इति पदस्य अनुवृत्तिः। तर्हि अत्र तिस्रः इत्यत्र अचिररितः इति सूत्रस्य अपवादत्वं वर्तते। तर्हि गुण एवमेव तिस्रः तिस्रः सवर्ण दीर्घस्यापि प्रथमयो पूर्व सवर्णः इति सूत्रेण सवर्ण दीर्घः अपि प्राप्तः, तस्यापि अपवादत्वं वर्तते तिस्रः इत्यत्रैव। गुण गुणस्य सप्तमी बहुवचने प्रिय तिस्री, प्रिय तिस्री शब्दात् नी विभक्तौ प्रिय तिस्री नी इति स्थिते प्रिय तिस्री ई इति स्थिते अत्र इको यणचि इति सूत्रेण यणादेशः तं प्रबाध्य ऋतोङी सर्वनामस्थानयोः ऋदन्ताङ्गस्य गुणः स्यात् नी सर्वनामस्थाने च परतः। नी प्रत्ययः वर्तते खलु, तर्हि सप्तम्येकवचने ऋतोङी सर्वनामस्थानयोः इति सूत्रेण गुणः प्राप्तः खलु, तस्य गुणस्य बाधनाय अचिररितः इति सूत्रस्य प्रवृत्तिः। तर्हि अत्रापि तिस्री शब्दस्य रेफान्तादेशः स्यात् अजादौ विभक्तौ परतः। तर्हि अत्र अजादि विभक्ति वर्तते ई विभक्ति, तस्मिन् परे रेफान्तादेशः भवति। तर्हि प्रिय तिसरि इत्युक्ते प्रिय तिस्री इति रूपं भवति। तर्हि अत्र गुणापवादत्वं वर्तते। एवं खलु स्वातन्त्र्येण गुणापवादत्वम्। अत्रापि यद्यपि ऋतोङी सर्वनामस्थानयोः प्रथमा बहुवचनेपि इत्यस्य प्राप्तिः भवति, किन्तु स्वातन्त्र्येण गुणापवादत्वं न वर्तते। प्रथमयोः पूर्वसवर्ण जसि च ऋतोङी सर्वनामस्थानयोः युको यणचि इत्येवम् अस्ति खलु, अत्र स्वातन्त्र्येण गुणापवादत्वं वर्तते खलु। एवमेव पंचमी एकवचने अप्राप्तं वर्तते। इको यणचि इति सूत्रं प्रबाध्यैव ऋतोङी सर्वनामस्थाने इति सूत्रं प्रवृत्तं खलु। इको यणचि इति सूत्रं प्रबाध्य ऋतोङी सर्वनामस्थानयोः इति सूत्रस्य प्रवृत्तिः। तदा कस्य गुणस्य प्राप्तिः वर्तते खलु, तर्हि गुणमपि अपवादत्वात् बाधित्वा अचिररितः इति सूत्रेण रेफादेशः विधीयते। अत्र प्रिय तिस्री च शब्दात् पंचम्येकवचने ङसि प्रत्यये प्रिय तिस्री अस् इति स्थिते अत्र ऋत उत इति सूत्रेण पूर्वपरयोः स्थाने उदादेशः प्राप्तः। तम उदादेशमपि बाधित्वा त्रिचतुरोः स्त्रियां अचिररितः इति सूत्रेण तिस्री शब्दावयव ऋकारस्य स्थाने रेफादेशः विधीयते। तथा च प्रिय तिस्रः इति रूपं भवति। तर्हि उत्वस्यापि अपवादत्वम् अचिररितः इति सूत्रे वर्तते। तर्हि अचिररितः इति सूत्रे गुणापवादत्वं दीर्घापवादत्वं उत्वापवादत्वं वर्तते। तर्हि अत्र गुण विधायक शास्त्रीय शाब्दबोधीय विषयता दीर्घ
दीर्घादेश विधायक सूत्रजन्य शाब्दबोधीय विषयता एवंच उत्वादेश विधायक सूत्रजन्य शाब्दबोधीय विषयता यह व्यापकत्वं वक्तव्यं खलु। अचिरारितः इति सूत्र घटक अच पद प्रयोज्य विषयतायाः व्याप्यत्वं वक्तव्यं। तदा एव व्याप्य बाध्य बाधक भावः भवितुमर्हति खलु। अत्र येन न प्राप्ति न्यायेन यस्य बाधकत्वं तत्र स्वपदेन अपवाद शास्त्रस्य ग्रहणं खलु। तर्हि अत्र अचिरारितः इत्यस्य अपवादत्वं वर्तते। तर्हि स्वम् अचिरारितः स्वघटकं पदम् अच इति पदम् स्वघटक पद प्रयोज्य विषयता कीदृशी शाब्दबोधीया विषयता वर्तते। रिवर्णांत तीसरी रिवर्णांतांगा भिन्न तीसरी शब्दाव्यवहितोत्तरत्व विशिष्ट अजादि प्रत्ययत्वावच्छिन्न विषयता अस्ति खलु। तर्हि अनया विषयतया व्याप्यतया भाव्यम्। तदा एव इदानीं स्वघटक पद प्रयोज्य स्वघटक अच पद प्रयोज्य शाब्दबोधीय विषयतानिष्ठ व्याप्यता निरूपित व्यापकता गुण दीर्घ उत्व विधायक शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयतायां वक्तुं शक्यते। यदि गुण दीर्घ उत्व विधायक शाब्दबोधीय विषयता भावाधिकरणे यदि अचिरारितः इत्येतत् सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता यदि भवेत् तदा व्याप्यत्वं वक्तुं शक्यते। व्याप्यत्वं नाम तद अभावाधिकरण निरूपित अवृत्तित्वम्। एवञ्च यत्र व्यापक विषयता न वर्तते गुण दीर्घ उत्व विधायक शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयता नास्ति तत्र अचिरारितः इति सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता न भवेत्। तदा एव बाधकत्वं भवति। किन्तु तथा न संभवति। कुतः इति चेत् अत्र ता प्रत्यये ता इत्यत्र अजादि प्रत्ययत्वम् अस्ति न वा। तर्हि अच पद प्रयोज्य शाब्दबोधीय विषयता ता प्रत्यये अस्ति न वा। अचिरारितः इति सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयताधिकरणं ता भवति। किन्तु तत्र केनचित् सूत्रेण गुणस्य प्राप्तिः न वर्तते अस्ति। अर्थात गुण दीर्घ उत्व विधायक शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयतान्यतमत्वं नास्ति। अन्यतमापि विषयता न वर्तते। यदि एकापि विषयता स्यात् तर्हि अन्यतमा विषयता अस्ति इति वक्तुं शक्यते स्म। अत्र पश्यन्तु प्रियतिस्री टा अस्ति खलु। अत्र ऋतोऽङि सर्वनाम स्थानयोः जसि च इति सूत्रेण गुणः विधीयते। गुण विषयता अस्ति नास्ति। एवञ्च दीर्घः प्रथमयो पूर्वसवर्णः इति सूत्रेण दीर्घः विधीयते। तदीय विषयता अस्ति नास्ति। ऋतौत् इति सूत्रेण उत्वं विधीयते। तदीय विषयता अस्ति नास्ति। तर्हि ता ओस् प्रियतिस्री ओस् इत्यत्रापि अन्यतम विषयता न वर्तते। गुण दीर्घ उत्व विधायक शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयतान्यतमत्वं नास्ति। ओसी वर्तते किन्तु अचिरारितः इति शास्त्रीय अच इति शास्त्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता अस्ति। तर्हि टा ओस् ङि इत्यत्र तु वर्तते गुण विषयता अस्ति। ङे टा ङे ओस् इत्यादि स्थलेषु अपवादत्वेन अभीप्सित शास्त्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता अस्ति। किन्तु
उत्सर्गत्वेनाभिप्सित गुण दीर्घ उत्व विधायक शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयतान्यतमत्वं न वर्तते इति कृत्वा अचिररितः इति शास्त्रजन्य शाब्दबोधीया अच पद प्रयोज्य विषयता व्याप्य विषयता न जाता चेत इदानीं बाधकत्वं न स्यात्। तथा च अचिररितः इति सूत्रे गुणदीर्घोत्वानाम् अपवादः इति यदुक्तं तत् व्यर्थं स्यात्। अवगतं? तदा एतैः उच्यते अचिररितः इति सूत्र घटकम् अचपदम् बाध्य शास्त्रीय निमित्त परम वर्तते। बाध्य शास्त्रस्य निमित्तता यस्मिन् यस्मिन् अजादि प्रत्यये वर्तते तत्परम अचिररितः इति सूत्र घटकम् अचि इति पदं वर्तते। अर्थात बाध्य शास्त्रं किमस्ति? गुण। तर्हि गुणस्य निमित्तता सर्वनाम स्थाने अथ च नि तत्रैव अंतर्भावः भवति जस इत्यस्य। जल पी लो भाई। प्रलय जी आज नाराज, जल आप नहीं पी रहे हैं, पी लीजिए। और दिन बोतल खत्म कर देता है, मैं 7 दिन से देख रहा हूं। आज पी ही नहीं रहा है। आप पीते रहते हैं इसीलिए हम ताजा हैं। तरी अत्र अचिररितः इति सूत्र घटकम यत् अचि इति पदं वर्तते तत् बाध्य शास्त्रीय निमित्त परम वर्तते। तर्हि बाध्य शास्त्रं वर्तते गुण विधायकं शास्त्रं जसि च ऋतोनि सर्वनाम स्थानयोः इति सूत्रम्। तर्हि सर्वनाम स्थान संज्ञक प्रत्यय घटकः यः अजादि प्रत्ययः तत्परम अस्ति अचिररितः इति सूत्र घटकम् अचि इति पदम्। एवमेव द्वितीयं वर्तते ऋत उत। तर्हि नसिंयोः घटकः यः अकारः तस्मिन् परतः ऋकारस्य अकारस्य स्थाने च उदादेशः स्यात्। तर्हि ङसि ङस् घटक अकार पर एव अचपदं वर्तते न तु ङे इत्यत्र तु प्राप्तिः नास्ति। अतः ङे प्रत्ययस्य टा प्रत्ययस्य व्यावृत्तिः। एवमेव दीर्घः प्रथमयोः पूर्वसवर्णः दीर्घः अस्ति खलु। तर्हि प्रथमा द्वितीया संज्ञक प्रत्यय घटक अच पर एव अजादि प्रत्यय पर एव अचिररितः इति सूत्र घटकः अच्छब्दः वर्तते। एवंच यत्र यत्र बाध्य शास्त्र घटक पद प्रयोज्य विषयता वर्तते तत्र सर्वत्रापि अचिररितः इति सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता आगता। यतो हि अच पदम बाध्य शास्त्र निमित्त परम वर्तते। तर्हि बाध्य शास्त्रस्य निमित्तता यस्मिन् यस्मिन् अजादि प्रत्यये वर्तते तस्य सर्वस्यापि अजादि प्रत्ययस्य बोधकः कः अस्ति? अचिररितः इति शास्त्रं वर्तते। एवंच बाध्य शास्त्रस्य निमित्तता अजादि प्रत्ययेपि अस्ति अथ च हलादि प्रत्ययेपि अस्ति। तर्हि हलादि प्रत्यये शाब्दबोधीय विषयताश्रयत्वं हलादि प्रत्ययः भवति। तत्र अचिररितः इति सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयताश्रयत्वं न वर्तते इति कृत्वा अधिक देश वृत्तित्वेन बाध्य न अवगतम्। ऋतोङि सर्वनाम स्थानयोः सर्वनाम स्थाने परतः ऋदन्ताङ्गस्य गुणः विधीयते खलु। तर्हि सुप्रत्ययेपि ऋतोङि सर्वनाम स्थानयोः इति शास्त्र घटक सर्वनाम स्थान पद प्रयोज्य शाब्दबोधीय विषयता अस्ति न वा? तत्र अचिररितः इति सूत्र घटक अच पद प्रयोज्य शाब्दबोधीय विषयता नास्ति। तर्हि व्यापक विषयता
ऋतोङि सर्वनाम स्थानयोः इति सूत्र घटक सर्वनाम स्थान पद प्रयोज्य शाब्दबोधीय विषयता जाता न वा जाता खलु तर्हि अत्र अचिररितः इति सूत्र घटकम अच पदम बाध्यत्वेनाभीप्सितं यत् शास्त्रं वर्तते तस्य शास्त्रस्य निमित्तं यत् यत् तद घटकं यत् अजादि प्रत्ययः तस्य बोधक एव अचिररितः इति सूत्र घटकः अच शब्दः वर्तते तथा च इदानीम् अच पद प्रयोज्य शाब्दबोधीय विषयतायाः अन्यतमत्वेन रूपेण बाध्य शास्त्र घटक पद प्रयोज्य शाब्दबोधीय विषयता व्यापक विषयता भवति। अतः अचिररितः इति शास्त्रेण अन्यतमत्वावच्छिन्न व्यापकतावत् विषयताक शास्त्राणां गुण दीर्घ उत्वानां बाधः भवति। अवगतम्? तर्हि एतावता प्रबन्धेन बाध्यत्वे बीजम् उपवर्णितम्। बाध्य शास्त्रं किं किं शास्त्रं भवति एवं खलु। तर्हि बाध्यत्वे बीजम् उपवर्ण्य बाधकत्वे किं बीजं किं शास्त्रं बाध्यं भवति स्वघटक पद प्रयोज्य शाब्दबोधीय विषयता विशिष्ट धर्मावच्छिन्न व्यापकतावत् विषयताक शास्त्रं बाध्यं भवति खलु स्वेन बाध्यते। तर्हि बाध्यत्वे बीजम् उपवर्ण्य इदानीं बाधकत्वे बीजम् उच्यते। बाधकत्वे किं बीजं तदप्राप्ति योग्ये अचारितार्थ्यं हि एतस्य बाधकत्वे बीजम् एवं खलु। तर्हि अपवाद पदार्थः समाप्तः। इदानीं बाधकत्व बीजम् उपवर्ण्यते तद मूले उक्तं खलु तदप्राप्ति योग्ये अचारितार्थ्यं हि एतस्य बाधकत्वे बीजम्। एतच्च चतुर एक बार बात लीजिए प्रलय जी। सामान्य धर्मावच्छिन्न उद्देश्यताक शास्त्रत्वं बाध्यत्वे बीजम् उपवर्ण्य विशेष सामान्य माने व्यापक धर्मावच्छिन्नोद्देश्यताक शास्त्रत्वं बाध्यत्वे बीजं वर्तते। यत्र व्यापक धर्मावच्छिन्नोद्देश्यताक शास्त्रत्वं भवति तस्य शास्त्रस्य बाध्यत्वं भवति इति। बाध्यत्वे किं बीजं अत्रापि उद्देश्यता पदेन शाब्दबोधीय विषयता ग्राह्या। व्यापक धर्मावच्छिन्न शाब्दबोधीय विषयताक शास्त्रत्वं बाध्यत्वे बीजम् उपवर्ण्य बाधकत्वे बीजम् आह। बाधकं किं शास्त्रं वृद्धिरेचि इति शास्त्रं बाधकं भवति। कुतः बाध्यं तु आद्गुण इति शास्त्रं भवति। यतोहि तस्मिन् शास्त्रे व्यापक धर्मावच्छिन्न शाब्दबोध व्यापक धर्मावच्छिन्न विषयताक शास्त्रत्वं वर्तते। अतः आद्गुण इति शास्त्रं बाध्यं भवति। वृद्धिरेचि इति शास्त्रं बाधकं कथं भवति न तद् वक्तव्यमस्ति इदानीम्। इति बाधकत्वे बीजं दर्शयितुं नागेशभट्टेन उक्तं तदप्राप्ति योग्ये अचारितार्थ्यं हि एतस्य बाधकत्वे बीजम् एवं खलु। तदप्राप्ति योग्ये अचारितार्थ्यम् उत्सर्ग शास्त्रस्य अप्राप्ति योग्ये स्थले यस्य शास्त्रस्य अचारित्यार्थं भवति तच्छास्त्रम् उत्सर्ग शास्त्रस्य बाधकं भवति। तर्हि बाधकत्वे बीजं किमस्ति उत्सर्ग शास्त्रस्य अप्राप्ति योग्य स्थले अचरितार्थत्व बाधकत्वे बीजं। बाधकत्वे किं बीजम् अस्ति उत्सर्ग शास्त्रस्य अप्राप्ति योग्य स्थले अचरितार्थत्व अथवा अचारितार्थ्य इति बाधकत्वे बीजं वर्तते। एतत् चतुर्विधं भवति। बाधकत्व बीजं चतुर्विधं। प्रथमं तदप्राप्ति योग्ये अचारितार्थ्यं, द्वितीयं
तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्यम। तृतीयं तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यम। चतुर्थं तदप्राप्ति योग्ये अचारितार्थे सति अपवाद शास्त्र प्रवृत्त्युत्तरम उत्सर्ग शास्त्र प्रवृत्ति संभावनायाम अपवाद शास्त्र प्रणयन वैयर्थ्य संभावना रूपम इति चत्वारि बाध बीजानि वर्तन्ते। तदप्राप्ति योग्ये अचारितार्थ्यम इत्यस्य उदाहरणम् आद्गुणः इत्यस्य अप्राप्ति योग्ये अचारितार्थ्यम वृद्धिरेचि इति शास्त्रस्य वर्तते। इति बाधकत्वे प्रथम बाध बीजं वर्तते वृद्धिरेचि इति शास्त्रे, अतः वृद्धिरेचि इति शास्त्रम् आद्गुणः इति शास्त्रस्य बाधकं भवति। द्वितीयं वर्तते तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्यम। इदमेव बाधबीजं तक्रकौण्डिन्य न्याय इति कथ्यते। यत्र तक्रकौण्डिन्य न्यायेन बाध्यबाधक भावः तत्र द्वितीय बाधबीजेन बाधः भवति। तद्दर्शयामि। इदानीं तदप्राप्ति योग्ये अचारितार्थे सति एवं खलु कृते चारितार्थ्यम। यथा हे रमे, रमा शब्दात् सुविभक्तौ रमा सु, अत्र संबुद्धौ च इति सूत्रेण आपः यत्वं विधीयते। तर्हि रमे सु इति जाते अत्र एङ् हरस्वात् संबुद्धे इति सूत्रेण संबुद्ध्यवयवस्य फलः लोपः भवति। तेन हे रमे इति रूपं सिद्ध्यति। रमासु इत्यवस्थायां हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रेण सुसंबंधी अप्रिक्त हलः लोपः प्राप्तः वर्तते। यतो हि रमा इति आवन्तम् अंगमस्ति। आवन्तात् ण्यन्तात् आवन्तात् परस्य सुतिसि इत्येतत् संबंधी अप्रिक्त हल लुप्यते इत्यर्थकेन हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रेण अत्र सुलोपः प्राप्तः अस्ति न वा? तर्हि हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रस्य अप्राप्ति योग्य स्थले संबुद्धौ च इति सूत्रस्य अचारितार्थ्यम् अस्ति न वा? यत्र यत्र संबुद्धौ च इति सूत्रस्य प्राप्तिः तत्र सर्वत्रापि हलन्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इत्यस्य प्राप्तिः भविष्यति न वा? भविष्यति खलु। तर्हि हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रस्य अप्राप्ति योग्य स्थले अचारितार्थ्यम् अस्ति न वा? संबुद्धौ च इति सूत्रस्य अस्ति खलु। तर्हि तदप्राप्ति योग्ये अचारितार्थे सति इदानीं तदप्राप्ति योग्ये अचारितार्थ्यं कीदृशं ग्राह्यम् अस्ति? तर्हि तद् विधेया घटितमेव तदप्राप्ति योग्ये अचारितार्थ्यं ग्राह्यम् इति अग्रे अस्ति। इत्युक्ते अस्य व्याख्याने अहं वदिष्यामि। तर्हि तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्यम। कृते चारितार्थ्यम इत्युक्ते द्वितीयं बाधबीजं किमस्ति? तद कृते अचारितार्थ्यम। अचारितार्थे सति कृते चारितार्थ्यम। तृतीयम् अस्ति तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यम। तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यम अचारितार्थ्यम इति तृतीयं बाधबीजं वर्तते। द्वितीयम् अस्ति तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्यम चारितार्थ्यम वर्णयामि। तर्हि रमासु इत्यवस्थायां हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रेण इदानीं सुलोपः प्राप्तः एवञ्च संबुद्धौ च इति सूत्रेण यत्वं भवति। एवं खलु। अस्यां स्थितौ बाधकं शास्त्रं किमस्ति? संबुद्धौ च इति बाधकं वर्तते।
अस्मिन् बाधकीय शास्त्रे तदप्राप्ति योग्ये अचारितार्थ्यम अस्ति न वा? अस्ति खलु? बाधनोत्तरं चारितार्थ्यं भवति न वा? तस्य भवति। कथं भवति इति प्रक्रियां यदा वदामि तदा अवगमः स्यात्। रमासु इत्यवस्थायां हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रेण सुलोपः प्राप्तः वर्तते, अथ च संबुद्धौ च इति सूत्रेण एत्वं प्राप्तं वर्तते। तर्हि हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रं प्रबाध्य संबुद्धौ च इति सूत्रेण एत्वं विधीयते। तर्हि रमे सु इति स्थिते इदानीं हल्ङ्याभ्यो दीर्घात् इति सूत्रेण सूत्रस्य यदा प्रवृत्ति स्यात् तदा किं स्यात्? सुलोपः स्यात् खलु? इदानीं संबुद्धौ च इति शास्त्रेण हलङ्याभ्यो दीर्घात् इति सूत्रस्य बाधे कृते हल्ङ्याभ्यो दीर्घात् इति सूत्रस्य प्रवृत्तिः अत्र न भवति, तावतापि एङ्हरस्वात् संबुद्धे इति सूत्रेण सुलोपः भवति। तेन हे रमे इति रूपं सिद्ध्यति। तर्हि अत्र संबुद्धौ च इत्यत्र तदप्राप्ति योग्ये अचारितार्थे सति कृते यत्वे कृते चारितार्थ्यं वर्तते। चारितार्थ्यम् इत्युक्ते कस्य चारितार्थ्यं? यदा संकोच्य संकोचक भावः भविष्यति तदा ज्ञानं भवति। चारितार्थ्यं कस्य भवति? सुलोपस्य चारितार्थ्यं भवति। तदप्राप्ति योग्ये अचारितार्थे सति इदानीं संबुद्धौ च इति सूत्रेण यत्वे कृते एङ्हरस्वात् संबुद्धे इति सूत्रेण सुलोपः भवति इति द्वितीयं बाधबीजम्। तृतीयं तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यं यथा सर्वेषाम्। अत्र ह्रस्व नद्यापो लुट् इति सूत्रस्य अप्राप्ति योग्य स्थले आमि सर्वनाम्नः सुट् इति सूत्रस्य अचारितार्थ्यं वर्तते। तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यम् इत्यस्य उदाहरणं रमायाम् इति। रमा शब्दात् ङी विभक्तौ रमा ङी इति स्थिते अत्र ह्रस्व नद्यापो नुट् ङेरां नद्यां निभ्यः इति सूत्रेण ङेः स्थाने आम् आदेशः प्राप्तः। एवञ्च याडापः इति सूत्रेण याडागमः अपि प्राप्तः वर्तते। यदि याडागमः स्यात् पूर्वं तदा रमा या ङी इति स्थिते ङेरां नद्यां निभ्यः इति सूत्रेण ङेः आम् आदेशः न स्यात्। कुतः? ङेरां नद्यां निभ्यः इति सूत्रे ङेः इति निर्दिश्य ङे इत्यत्र निर्दिश्यमानत्वं वर्तते। निर्दिश्यमानत्वं नाम षष्ठी प्रकृतिजन्य प्राथमिकोपस्थिति विषयताश्रयत्वम्। तर्हि रमा या ङी इति स्थिते अत्र निर्दिश्यमानत्वं केवलं ङी प्रत्यये एव अस्ति। या ङी इत्यत्र निर्दिश्यमानत्वं न वर्तते। कुतः? यदागम परिभाषया ङी ग्रहणेन या ङी इत्यस्य ग्रहणे अपि या ङी इत्यत्र षष्ठी प्रकृतिजन्य प्राथमिकोपस्थिति विषयताश्रयत्वं न वर्तते। एवं खलु? न वर्तते चेत् तत्र याडापः इति सूत्रस्य अप्राप्ति योग्य स्थले याडापः इति सूत्रस्य प्राप्तिः कुत्र कुत्र भवति? ङित् वचनेषु। याडापः इत्यस्य प्राप्तिः कुत्र? ङिद् वचनेषु। ङेरां नद्यां निभ्यः इत्यस्य प्राप्तिः कुत्र? केवलं ङी प्रत्यये। अयम् एकं ङिद् वचनं विशेष रूपं वर्तते। तर्हि याडापः इति सूत्रस्य अप्राप्ति योग्य स्थले अचारितार्थ्येपि अचारितार्थ्यम् अस्ति न वा? ङेरां नद्यां निभ्यः इत्यत्र यदि याडापः इति सूत्रं पूर्वं प्रवृत्तं स्यात् तदा अचारितार्थ्यं स्यात्। कस्य? ङेरां नद्यां निभ्यः इत्यस्य। यतोहि या ङी इत्यस्य निर्दिश्यमानत्वाभावेन तस्य स्थाने आमादेशः न भवति। यद्यपि ङी इत्यस्य निर्दिश्यमानत्वं वर्तते किन्तु तस्य स्थानेपि आमादेशः न स्यात्। कुतः? यतोहि अत्र ङेरां नद्यां निभ्यः
अत्र पंचमी वर्तते। पंचमी श्रुत्या तस्मादित्युत्तरस्य अस्याः परिभाषायाः उपस्थितिः स्यात्। तथा सति आवन्त अंगाव्यवहितोत्तरत्व विशिष्टस्य ङी इत्यस्य स्थाने आमादेशः। मध्ये याट् इत्यस्य याड् आगमस्य व्यवधानम् अस्ति न वा? अतः तदप्राप्ति योग्ये अचारितार्थे सति इत्युक्ते याडापः इति सूत्रस्य अप्राप्ति योग्य स्थले अचारितार्थे सति कृते अचारितार्थ्यम। यदि याडापः इति सूत्रं कृतं स्यात् तथा सति अचारितार्थ्यम स्यात्। एवं खलु? तर्हि तदप्राप्ति योग्ये अचारितार्थे सति कृते अचारितार्थ्यम कुत्र अस्ति? नहीं नहीं ङेरां नद्यां निभ्यः। तर्हि ङेरां नद्यां निभ्यः इत्यत्र तृतीयं बाधबीजं वर्तते, बाधकत्वबीजं तृतीयं वर्तते। चतुर्थं तदप्राप्ति योग्ये अचारितार्थे सति अपवाद शास्त्र प्रवृत्तौ उत्सर्ग शास्त्र प्रवृत्तौ अपवाद शास्त्र प्रवृत्तुत्तरम उत्सर्ग शास्त्र प्रवृत्तौ अपवाद शास्त्र प्रणयन वैयर्थ्य संभावना रूपम चतुर्थम बाधकत्व बीजम वर्तते। यथा कुलम इत्यत्र कुलसु इति स्थिते अत्र समोर नपुंसकात् इति सूत्रेण सु प्रत्ययस्य अम् प्रत्ययस्य च लुक् प्राप्तः तं प्रबाध्य अतोम इति सूत्रेण अमादेशः भवति। अमी पूर्व इति सूत्रेण पूर्व रूपे कृते कुलम इति रूपं भवति। एवं खलु? अत्र समोर नपुंसकात् इति सूत्रम् अपवादत्वात् अतोम इति सूत्रं प्रबाध्य प्रवर्तते। अत्र समोर नपुंसकात् इति सूत्रस्य अप्राप्ति योग्य स्थले अतो ओम इति सूत्रस्य अचारितार्थ्यम् अस्ति न वा? अस्ति। तर्हि तदप्राप्ति योग्ये अचारितार्थे सति अपवाद शास्त्र प्रवृत्त्युत्तरम्। अपवाद शास्त्रं किमस्ति? अतोम। तर्हि समोर नपुंसकात् इति सूत्रम् अपवादत्वात् प्रबाध्य अतोम इति सूत्रेण अमादेशः सोः स्थाने कृतः। तर्हि कुल अम् इति जातम्। इदानीं यदि समोर नपुंसकात् इति सूत्रेण पुनः अमः यदि लुक् विहितं स्यात् तथा सति अतोम इति अपवाद शास्त्रस्य वैयर्थ्यम् अस्ति न वा? अस्ति खलु? तर्हि कुलम् इत्यत्र समोर नपुंसकात् इति सूत्रस्य अप्राप्ति योग्य स्थले अतोम इति सूत्रस्य अचारितार्थ्यं वर्तते इति तदप्राप्ति योग्ये अचारितार्थ्यम् आगतम्। एवञ्च अपवाद प्रवृत्त्युत्तरम् उत्सर्ग शास्त्र प्रवृत्तौ। अपवाद प्रवृत्त्युत्तरम् इत्युक्ते अतोम इति सूत्रेण अमादेशः विहितः। अपवाद प्रवृत्त्युत्तरम् उत्सर्ग शास्त्र प्रवृत्तौ समोर नपुंसकात् इति सूत्रस्य प्रवृत्तौ इदानीम् अतोम इति सूत्रेण विहितस्य सोः स्थाने अमादेशस्य लुक् स्यात्। तर्हि अतोम इति सूत्रस्य प्रणयनमेव व्यर्थं स्यात्। तर्हि अपवाद शास्त्र प्रवृत्तुत्तरम् उत्सर्ग शास्त्र प्रवृत्तौ अपवाद शास्त्र प्रणयन वैयर्थ्य संभावना। एवं खलु? इति चतुर्थं बाधबीजं वर्तते। अत्र द्वितीय बाध विजये किंचित वक्तव्यमस्ति। वस्तुतः द्वितीय बाध बीजेन ङेरां नद्यां निभ्यः नहीं तृतीय बाध बीजेन अस्ति। द्वितीय बाध बीजस्य उदाहरणं किं दर्शितम्? तदेव वदामि। रमा इत्यत्र हे रमे इत्यत्र प्रथम बाध बीजेन बाधः। प्रथम बाध बीजे तदप्राप्ति योग्ये अचारितार्थ्यम्। तदप्राप्ति योग्ये अचारितार्थ्यम् इत्युक्ते इदानीं हलन्याभ्यो दीर्घात् सुचिस्य पृक्तं हल इति सूत्रस्य अप्राप्ति योग्य स्थले संबुद्धौ च इत्यस्य अचारितार्थ्यं वर्तते। अतः हलन्याभ्यो दीर्घात् सुचिस्य पृक्तं हल इति सूत्रं संबुद्धौ च इति सूत्रेण
बाध्यते तत्र संबुद्धौ च इति सूत्रे प्रथम बाध बीजम वर्तते तद प्राप्ति योग्ये अचारितार्थ्य रूपम प्रथम बाधकत्व बीजम। द्वितीयं यत् बाध बीजम वर्तते तत्र उदाहरणं रमे इति दत्तं, रमे इति नास्ति अपितु अस्य ह्रस्व नद्यापो नुट् इति सूत्रस्य बाधकम् आमिसर्वनाप् इति आमिसर्वनाम्नः सुट् इति सूत्रं भवति। तर्हि आमिसर्वनाम्नः सुट् इति सूत्रे द्वितीयं बाधबीजं वर्तते तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्य रूपम्। ह्रस्व नद्यापो नुट् इति सूत्रस्य अप्राप्ति योग्य स्थले आमिसर्वनाम्नः सुट् इत्यस्य अचारितार्थ्यं वर्तते। यदा नुडागमः क्रियते तदा यदागम परिभाषया नुड् विशिष्टे आम्त्वातिदेशेन आमिसर्वनाम्नः सुट् इत्यस्य चारितार्थ्यमपि संभवति। तर्हि तदप्राप्ति योग्ये अचारितार्थे सति उत्सर्गे कृते आमिसर्वनाम्नः सुट् इत्यस्य प्रवृत्ति संभवात् चारितार्थ्यं भवति। तर्हि ह्रस्व नद्यापो नुट् इति सूत्रस्य बाधकं यत् आमिसर्वनाम्नः सुट् इति सूत्रं वर्तते तत् द्वितीयेन बाधबीजेन तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्य रूपम् द्वितीयं यद् बाधकत्व बीजं तेन भवति। अतः पूर्वं व्यत्यासः जातः आसीत् खलु, तर्हि तत् शोधनीयम्। प्रथम बाधबीजस्य उदाहरणं हेरमे अर्थात् हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रस्य संबुद्धौ च इति सूत्रेण बाधः भवति। तत्र संबुद्धौ च इति सूत्रे प्रथम बाधकत्व बीजं वर्तते तदप्राप्ति योग्ये अचारितार्थ्य रूपं प्रथम बाधकत्व बीजं। ह्रस्व नद्यापो नुट् इत्यस्य नः सुट् इत्यनेन सूत्रेण बाधः भवति। तत्र आमिसर्वनाम्नः सुट् इति सूत्रे द्वितीयं तदप्राप्ति योग्ये अचारितार्थे सति कृते चारितार्थ्य रूपं द्वितीयं बाधकत्व बीजं वर्तते। तृतीयं रमायाम् अत्र याडापः इति सूत्रम् अपवादत्वात् ङेरां नद्यां निभ्यः इति सूत्रं बाधते। तत्र याडापः इति सूत्रस्य अप्राप्ति योग्य स्थले अचारितार्थे सति कृते याडागमे कृते ङेरां नद्यां निभ्यः इत्यस्य अचारितार्थ्यं भवति। यतो हि मध्ये याडागमस्य व्यवधानस्य सत्वात् पंचम्यन्तार्थस्य साक्षात् निर्दिश्य पदार्थेव अन्वय स्वीकारात् अत्र ङे इत्यस्य स्थाने ङेरां नद्यां निभ्यः इति सूत्रेण आमादेशः न स्यात्। तर्हि तदप्राप्ति योग्ये अचारितार्थे सति तत्पदेन याडापः इत्यस्य अप्राप्ति योग्ये अचारितार्थे सति कृते याडागमे कृते अचारितार्थ्यं ङेरां नद्यां निभ्यः इत्यस्य वर्तते इति तृतीय बाधकत्व बीजं ङेरां नद्यां निभ्यः इत्यत्र वर्तते। चतुर्थं समोर्नपुंसकात् इत्यस्य अतोम् इति सूत्रेण बाधकत्वं वर्तते। तर्हि अतोम् इति सूत्रे चतुर्थं बाधकत्व बीजं वर्तते इति उदाहरणम् अवगतं खलु, अत्र सन्देहः नास्ति। अत्र यत्र बाध्यबाधक भावः भवति तत्र सर्वत्रापि क्वचित् उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने क्वचिच्च उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदके एव संकोचः क्रियते। अपवाद शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन अपवाद शास्त्रीयोद्देश्यतावच्छेदकातिरिक्तत्वेन च संकोचः क्रियते। किमर्थम् अयं संकोचः? यदि न क्रियेत तथा सति उत्सर्ग शास्त्रीय शाब्दबोधे अप्रामाण्य शंका स्यात्। कथम्? अवर्णाद् अचि परतः पूर्वपरयोः स्थाने गुण एकादेशः भवति। कृष्ण एकत्वम् इत्यत्र
आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदका क्रान्तिः अस्ति न वा? अस्ति। गुणः न भवति, तत्र वृद्धिः भवति। तदा आद्गुणः इति शास्त्रेण यः शाब्दबोधः जातः तस्मिन् शाब्दबोधे अप्रामाण्य शंका स्यात्। अनेन सूत्रेण बोधितः अर्थः न प्रामाणिकः, यतो हि कृष्ण एकत्वम् इत्यत्र अचि परतः अवर्णात् अचि परे वर्तते, पूर्व परयोः स्थाने गुणः न भवति। अतः अप्रामाण्य शंका वारणाय, अप्रामाण्य संदेह वारणाय, अप्रामाण्यापत्ति वारणाय वा वृद्धिरेचि इति शास्त्रीय उद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वम् आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने क्रियते। तर्हि वृद्धिरेचि इति शास्त्रस्य अर्थात् वृद्धिरेचि इति शास्त्रस्य यद् उद्देश्यं वर्तते तदतिरिक्तत्वम् आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने बोध्यते। तदनन्तरम् आद्गुणः इति सूत्रजन्यः वाक्यार्थबोधः अङ्गीक्रियते। अत्र वृद्धिरेचि इति शास्त्रीयम् उद्देश्यतावच्छेदकावच्छिन्नं भवति एजव्यवहित पूर्वत्व विशिष्ट अवर्ण। तदतिरिक्तत्वम् आद्गुणः इति सूत्रीयोद्देश्यतावच्छेदकावच्छिन्ने बोध्यते। एवञ्च एजव्यवहित पूर्वत्व विशिष्टावरणातिरिक्तः यः अजव्यवहित पूर्वत्व विशिष्टः अवर्णः तस्य स्थाने गुणादेशः भवति। इदानीं कृष्ण एकत्वम् इत्यत्र आद्गुणः इति सूत्रेण गुणस्य प्राप्तिरेव नास्ति, यतो हि इदानीं संकोचे जाते इदानीं संकुचितं यद् उद्देश्यतावच्छेदकं वर्तते तत्तु कृष्ण एकत्वं गंगा ओघः इत्यादौ नास्ति, अस्ति नास्ति। अतः इदानीम् अत्र गुणः कथं न भवति इति सन्देहः न भवति। तर्हि सर्वत्र प्रथमवादबीजस्थले, द्वितीयवादबीजस्थले, तृतीयवादबीजस्थले च उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने क्वचित् अपवाद शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन अपवाद शास्त्रीय विधेय घटित लक्षातिरिक्तत्वेन च संकोचः सर्वत्र करणीय एव। अन्यथा उत्सर्ग शास्त्रीय शाब्दबोधस्य अप्रामाण्यापत्तिः स्यात्। एवं खलु? द्वितीयं किं दलमुक्तम्? अपवाद शास्त्रीय विधेय घटित इति। इदानीं संकोचः करणीयः वर्तते। यथा आमि सर्वनाम्नः सुट् इत्यनेन ह्रस्वनद्यापो नुट् इत्यस्य बाधः भवति खलु? तर्हि अत्र आमि सर्वनाम्नः सुट् इति अत्र यदि केवलं ह्रस्वनद्यापो नुट् इति शास्त्रीय उद्देश्यतावच्छेदकावच्छिन्ने, ह्रस्वनद्यापो नुट् इति सूत्रीय उद्देश्यतावच्छेदकं वर्तते ह्रस्वान्ताङ्गाभ्यवहितोत्तरत्व विशिष्ट आम् उद्देश्यं वर्तते। ह्रस्वनद्यापो नुट् इति सूत्रीय उद्देश्यं किं भवति? ह्रस्वान्त आवन्त नद्यन्त एतद् अन्यतम अंगाभ्यवहितोत्तरत्व विशिष्ट आम्। अस्मिन् आमि यदि अदन्त सर्वनामाभ्यवहितोत्तरत्व विशिष्ट आमातिरिक्तत्वेन संकोचः क्रियते, एतावदेव संकोचः क्रियेत। तथा सति अदन्त सर्वनामाभ्यवहितोत्तरत्व विशिष्ट आम भिन्नस्य ह्रस्वान्त अंगाभ्यवहितोत्तरत्व विशिष्टस्य आमः नुडागमः स्यात् इति सूत्रार्थः स्यात् खलु? तर्हि सर्व साम इति जाते अत्र ह्रस्वान्त सर्वनामाभ्यवहितोत्तरत्व विशिष्ट आम भिन्न ह्रस्वान्त अंगाभ्यवहितोत्तरत्व विशिष्ट आम वर्तते। यतो हि यथा यदागम परिभाषया सुड विशिष्टे आमत्वं बोध्यते स्म, नुड विशिष्टे आमत्वं बोध्यते स्म, तद्वत् सुड विशिष्टेपि आमत्वं बोधयितुं शक्यते। तर्हि अत्र प्रश्नः स्यात् सुडागमे कृते कथं न नुडागमस्य प्रवृत्तिः? न अवगतम्। सर्व आम इति स्थिते आमि सर्वनाम्नः सुट् इति सूत्रेण सुडागमः कृतः खलु?
सुडागमे कृते पुनः नुडागमस्य प्रवृत्ति कुतो न भवति? यदागम परिभाषया सुड विशिष्टे आमत्वं भवतु, तर्हि अपवाद शास्त्रस्य प्रवृत्त्यनन्तरम् उत्सर्ग शास्त्रस्य प्रवृत्ति कुतो न भवति? तदर्थम् अपवाद उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्रीय विधेय घटित लक्ष्यातिरिक्तत्वेन संकोचः करणीयः। अर्थात तादृश एव आम ग्राह्यः यह आम सुट घटितः न भवेत्। तर्हि अत्र यदागम परिभाषया सुड विशिष्टे आमत्वं भवतु, किन्तु आम सुट घटितः वर्तते अघटितो वा? अतः स्वविधेय घटितातिरिक्तत्वेनापि उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने संकोचः करणीयः। आमी सुट घटितातिरिक्तत्वेनापि संकोचः करणीयः। अतएव उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन संकोचे कृते सुडागमात् पूर्वं नुडागमः न भवति, स्वविधेय घटितातिरिक्तत्वेन संकोचे कृते च सुडागमात् परमपि नुडागमः न भवति। अवगतं खलु? हाँ, तर्हि एकवार तच्च चतुर्विधम तदप्राप्ति योग्ये अचारितार्थ्यम तदप्राप्ति योग्ये अचारितार्थ्ये सति कृते चारितार्थ्यम तदप्राप्ति योग्ये अचारितार्थ्ये सति कृते अचारितार्थ्यम तदप्राप्ति योग्ये अचारितार्थ्ये सति अपवाद शास्त्र प्रवृत्त्युत्तरम उत्सर्ग शास्त्र प्रवृत्तौ अपवाद शास्त्र प्रणयन वैयर्थ्य संभावना चेति। अत्र तदप्राप्ति योग्ये अचारितार्थ्यम अस्ति खलु? तदप्राप्ति योग्ये अचारितार्थ्यम तद विधेय घटितातिरिक्त एव ग्राह्यः। अर्थात तद विधेय घटितातिरिक्ते यदि अचारितार्थ्यम भवति तदा एव तद विधेय तदप्राप्ति योग्ये अचारितार्थ्यम स्यात्। तद विधेय घटितेपि उत्सर्ग शास्त्रस्य अचारितार्थ्यम भवति खलु? उत्सर्ग शास्त्रस्य एकदा प्रवृत्ति जाता तदा पुनः प्रवृत्तिर्भवति। तर्हि तद विधेय घटितातिरिक्ते अचारितार्थ्यम तदप्राप्ति योग्ये अचारितार्थ्यम इत्यस्य अर्थः। तेन तद विधेय घटिते अपवादत्वेन जिघृक्षित शास्त्रस्य प्रवृत्तौ अपि तदप्राप्ति योग्ये अचारितार्थ्यम भवत्येव। तस्य अग्रे प्रयोजनं वक्ष्यते। अत्र तदप्राप्ति योग्यञ्च तद्विधेय घटितं बोध्यम्। तदप्राप्ति योग्यञ्च तद्विधेय अघटितं बोध्यम्। तेन तद्विधेय घटिते अपवादत्वेन जिघृक्षित शास्त्रस्य प्रवृत्तौ अपि न क्षतिः। तेन तद्विधेय घटिते तदप्राप्ति योग्ये अपवादत्वेन जिघृक्षित शास्त्रस्य चारितार्थेऽपि न क्षतिः। तत्र आद्येन बाधबीजेन उत्सर्गस्य पूर्वम् अप्रवृत्तिरित्येव आद्येन बाधबीजेन उत्सर्गस्य पूर्वम् अप्रवृत्तिः इत्येव बोध्यते। भट्टजी, आद्येन बाधबीजेन अत्र अपवादत्वं किम् अस्ति? उत्सर्गस्य पूर्वम् अप्रवृत्तिः इत्येव अपवादत्वम्। उत्सर्ग शास्त्रस्य पूर्वं प्रवृत्तिः न भवति। तर्हि रमा सु इति स्थिते उत्सर्ग शास्त्रं वर्तते हलङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल, तस्य पूर्वं प्रवृत्तिः न भवति। पश्चात् एत्वे कृते तु सुलोपः भवत्येव। तर्हि उत्सर्गस्य पूर्वम् अप्रवृत्तिः इत्येव अपवादः। तथा च उत्सर्ग शास्त्रीय उद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्र तर्हि प्रथम बाध बीजेन किं क्रियते? उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन संकोचः क्रियते। उत्सर्ग शास्त्रं वर्तते हलङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रम्। अपवाद शास्त्रं वर्तते सम्बुद्धौ च इति सूत्रम्। एवं खलु? तर्हि उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने आगच्छन्तु। उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने अर्थात हलङ्याभ्यो दीर्घात्
सुतिस्य पृक्तम हल इति शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने इति शास्त्रीयम् उद्देश्यतावच्छेदकं कीदृशं वर्तते? न्यन्तावन्तांगाव्यवहितोत्तरत्व विशिष्ट सूतिसी संबंधी अप्रिक्त हल इति हलन्याभ्यो दीर्घात् सुतिस्य पृक्तम हल इत्येतत् शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ना वर्तते। तस्मिन् उद्देश्यतावच्छेदकावच्छिन्ने संबुद्धौ च इति शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन संकोचः क्रियते। अर्थात् सु हलन्याभ्यो दीर्घात् सुतिस्य पृक्तम हल इति सूत्रेण लुप्यमानः सुसंबंधी अप्रिक्त हल कीदृशः ग्राह्यः? तर्हि आवन्तांगाव्यवहितोत्तरत्व विशिष्ट संबुद्धि संज्ञक सु भिन्न एव सु हलन्याभ्यो दीर्घात् सुतिस्य पृक्तम हल इति सूत्र घटक सुसंबंधी अप्रिक्त हल इत्यनेन ग्राह्यः। तथा सति रमा सु संबोधने रमा सु इत्यत्र हलन्याभ्यो दीर्घात् सुतिस्य पृक्तम हल इति सूत्रस्य संकोचानन्तरं संकुचितावच्छेदकस्य उद्देश्यतावच्छेदक धर्मस्य अत्र अभावेन प्रवृत्तिः न भवति। संकुचितं यद् उद्देश्यतावच्छेदकम् अत्र वर्तते, संकुचितम् उद्देश्यतावच्छेदकं किमस्ति? आवन्तांगाव्यवहितोत्तरत्व विशिष्ट संबुद्धि संज्ञक सु भिन्नः आवन्तांगाव्यवहितोत्तरत्व विशिष्ट सुसंबंधी अप्रिक्त हल्त्वम् इति संकुचित उद्देश्यतावच्छेदक धर्मः लब्धः। सच धर्मः रमा सु इत्यत्र अस्ति नास्ति। तर्हि प्रथम बाद बीजेन उत्सर्ग शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नातिरिक्तत्वेन संकोचः। एवमेव आद्गुणः वृद्धिरेचि इत्यादि स्थलेपि आद्गुणः इति शास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने वृद्धिरेचि इति शास्त्रीय तादृश अवर्णातिरिक्तत्वेन एजव्यवहित पूर्वत्व विशिष्ट अवर्णातिरिक्तत्वेन संकोचे कृते कृष्ण एकत्वम् इत्यत्र आद्गुणः इति शास्त्रीय संकुचित उद्देश्यतावच्छेदक धर्मस्य अभावात् प्राप्तिरेव न भवति। तेन आद्गुणः इति सूत्रजन्य शाब्दबोधस्य अप्रामाण्यापत्तिः न भवति। न वा ऋषि वचने अप्रामाण्य शंका एवं खलु। हाँ। तथा च उत्सर्ग शास्त्रीय उद्देश्यतावच्छेदकावच्छिन्ने अपवाद शास्त्र प्रवृत्ति योग्य लक्ष्य घटकातिरिक्तत्वेन संकोचः यथा संबुद्धौ च इत्यस्य हल्ज्ञादि सूत्रा प्राप्ति योग्ये अचारितार्थ्येन एतत् प्रवृत्ति योग्य लक्ष्य घटकातिरिक्तत्वेन हल्ज्ञादि शास्त्रीय सुपदार्थे संकोचात् रमा स इत्यत्र हल्ज्ञादि सूत्रा प्राप्त्या। इदानीं यदा संकोचः क्रियते तदा हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रस्य संकुचित उद्देश्यतावच्छेदक रूपः यः धर्मः सः धर्मः रमासु इत्यत्र अस्ति नास्ति। तर्हि उद्देश्यतावच्छेदका क्रांतिरेव नास्ति। तर्हि हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रस्य प्राप्तिः न भवति। न भवति। एङ् ह्रस्वादिति सुलोभ सिद्धिः इति भाष्ये स्पष्टम्। इति भाष्ये स्पष्टम्। न चात्र द्वितीय बाध बीजेन निर्वाहः। इतः परम् वस्तुतः चत्वारि बाध बीजानि मया व्याख्यातानि वर्तन्ते। पंक्तिशः इदानीं केवलम् अध्ययनं तत् श्वः भविष्यति। वस्तुतः चत्वारि बाध बीजानि समाप्तानि वर्तन्ते। उदाहरणं दत्तं खलु। केवलं संकोच्य संकोचक भावः कथम् अस्ति इति केवलं पंक्तिशः भवन्तः पठन्ति अहं शृणोमि तदा पाठस्य समाप्तिः भविष्यति। एतावता बाध चत्वारि बाध बीजानि अथ च अपवाद पदार्थः चतुर्णां बाध बीजानां अपवाद पदार्थस्य च समाप्तिः जाता। एवं खलु। अवशिष्टस्तु न वर्तते। अस्तु तर्हि प्रार्थनया सभायाः समाप्तिः। श्वः केवलं पंक्तिशः वाचनं भविष्यति। अन्यत् सर्वं मया व्याख्यातं वर्तते।
ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां शारदां प्रणमामि।